संकीर्णनागाशवज्रनाणावसूर्यमल्यवतन्दीर्घायुः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु वरदमूर्ते श्रीमन्महागणाधिपतये नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः आदित्यदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः मातापितृभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः कालकामपरशुरामेभ्यो नमः शशिपुरन्ध्राभ्यां नमः उमामहेश्वराभ्यां नमः लक्ष्मी नारायणाभ्यां नमः एतत्कर्म प्रधान जगदम्बादिरुणादिगा सच्चिदानन्दस्वरूपिणी महालक्ष्मी परमेश्वर्ये नमः सर्वान्तर्यामी श्रीमद्गोपालकृष्णाय नमः विघ्नमस्तु धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शुक्लाम्बरधरन् विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वमङ्गलमाङ्गल्ये शुभे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनो मुनिः तदेव लग्नं सुभिदं तदेव तारापदं चन्द्रपदन्तदेव विद्यापदन्तैव पदन्तदेव लक्ष्मीपतेरेङ्गिरिगों स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषाम् इन्दीवर्षाम् हृदयस्थो जनार्दनः विनायकं गुरुं ब्रह्म विष्णुमहेश्वरान् सरस्वतीं प्रणम्य यादव सर्वकार्यार्थसिद्धये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वेश्वरकार्यसूत्रयस्त्रिभुवनेश्वरः दिव्यादिशुन्दनसिद्धिं ब्रह्मेशान जनार्दनः विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणो द्वितीये प्रारब्धे विष्णुमदे श्रीश्वेत्वारार्गल्पे वैव सप्तमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमतमे भरतखण्डे जम्बूद्वीपे गोदावर्याः दक्षिणे गिरिशदिवाहन श्रीकृष्णवर्तमाने व्यावहारिके कुरुति नाम संवत्सरे दक्षिणायने वर्षार्धौ श्रावणमासे शुक्लपक्षे अद्य पौर्णिमायां तिथौ इन्दुवासरे श्रवणदिवसनक्षत्रे मकरस्थिते चन्द्रे वृषभस्थिते श्रीनायकर्सिंहस्थिते श्रीसूर्ये वृषभस्थिते देवगुरुशेषेषु ग्रहेषु सत्सुशुभनामयोगेषु शुभकर्णे एवं ग्रहगुणविशेषविशिष्टायां शुभगुणनिधौ मम आत्मनः सकलशास्त्रश्रुति स्मृति पुराणोक्तफलप्राप्त्यर्थं श्रीब्रह्मण्यप्रीत्यर्थं कौशिकसगोत्रोत्पन्नेन गुरुप्रसादशर्मणा यजमानेन संकल्पित श्रीमद्देवी भागवत पारायण कर्मणि काश्यपावसारणे वृतः काश्यपावसारणे धृदिप्रवरानिकाश्यपगोत्रोत्पन्नः महेश शर्मा अहं जगदम्बा महालक्ष्मी परमेश्वरी प्रीत्यर्थम् अद्य तृतीयेऽध्याय पठनाख्यं कर्म करिष्ये तदङ्गत्वेन निर्विघ्नतासिद्ध्यर्थं महागणपतिस्मरणं सद्गुरुपादुकास्मरणं दुर्गाश्च करिष्ये पुस्तकाधिष्ठात्री सरस्वती पूजनं च करिष्ये गणानन्त्वाशौनको वृत्समुदो गणपतिर्जगते गणपतिस्मरणे विनियोगः ॐ गणपतिं वामहे कविं कवीनामुपमश्रवसमानं ज्येष्ठराजं ब्रह्मणस्पत आनश्रणवन्नुर्वेश्वेदसादो नमः ॐ भूर्भुवस्सुवः निर्विघ्नं कुरु ॐ नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः सर्वपादाभ्यः आचार्यसिद्धेश्वरपादुकाभ्यो नमो लक्ष्मीपतिपादुकाभ्यः श्रीगुरुपरमगुरु परमेश श्रीगुरुपरात् परगुरु सद्गुरुपादुकाभ्यो नमो नमः दुर्गे स्मृतारदभीतिमशेषन्तो स्वस्यै स्मृतामतिमते विश्वान्दारिद्र्यदुःखभयहारिणिकातुरन्या सर्वोपकारकरणाय सदारद्रजित्ता सर्वक्लेशापहर्त्री श्रीमद्दुर्गायै नमः पृथ्वीतिमन्त्रस्य मेरुवृषर्षि गुरुमो देवतातुर्नन्दः आसने विनियोगः ॐ पृथ्वीजातलोकादेवी त्वमृतनारदादण्डदारे मान् देवी वेदनं ऊर्ध्वरूपाक्षी तिष्ठते विषकाबन्धे चामुण्डे पराजिते अपसरबन्धुले भूताय भूताबन्धं ददाहाय भूताविघ्नकरादे गच्छन्तुवाज्ञया अपग्रामभूतानि सर्वेषां विरोधेन जप कर्म समारभे तीक्ष्णौ महाकाय कल्पान्तदानोपमभैरवाय नमस्तुभ्यं समुद्रवसने देवी पर्वतसनमण्डले विष्णुपत्ने नमस्तुभ्यं भारतवर्षं क्षमस्वे देवाः आयान्तु यातु धनाभयान्तु विष्णुदेवे जनं रक्षस्व भूमौ प्रादेशं कुर्यात् येभ्यो माता विश्वेदेवास्य वामदेवो मनुष्यगन्धनिवारणे विनियोगः ॐ येभ्यो मातामदो मद्विन्वदेभ्ययोषन्देवरदैतिरधीवरः उक्तचुष्मान् स्वप्नसस्तां आदित्यावनुमदा स्वस्तिये ॐ एवापितरे विश्वदेवायवृषयज्ञैर्विदेव नमताभिरभिः बृहस्पते पुरडावीरमन्दोऽयमुद्यामृतयोरेणाम् अस्य श्रीगवारणमन्त्रस्य ब्रह्मविष्णुरुद्रार्यः
श्रीमहाकालीमालक्ष्मी सरस्वत्यो देवताः नन्दाशाकम्बरे भीमाशक्त्याः रक्तरन्तिका दुर्गा रक्तरन्तिकासत्वानि जगदम्बा महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका सच्चिदानन्दस्वरूपिणी महालक्ष्मी परमेश्वरी प्रीत्यर्थे न्यासे जपे च विनियोगः ॐ ऐं अङ्गुष्ठाभ्यां नमः ॐ ह्रीं क्लीं क्लीं मध्यमाभ्यां नमः ॐ चामुण्डाय अनामिकाभ्यां नमः ॐ विच्चेकनिष्ठिकाभ्यां नमः ॐ ऐं ह्रीं क्लीं चामुण्डाय वरदकर्तकर्ताभ्यां नमः ॐ ऐं हृदयाय नमः ॐ ह्रीं श्रीदे स्वाहा ॐ क्लीं शिखाय विष्णो ॐ चामुण्डाय कवचाय ॐ विच्चेकनिष्ठिकाय ॐ ह्रीं क्लीं चामुण्डाय विच्चेकनिष्ठिकाय दिग्बन्धः कलशादिदेवतां भ्यो नमः नमस्करोमि पवित्रः पवित्रो वा सर्वावस्थांगतो विवाय स्मरे पुण्डरीकाक्षं समाह्याभ्यन्तरशुचिः पुण्डरीकाक्षाय नमः शुद्धोदिगदात्मनं प्रोक्षपूजाद्रवणे च सम्प्रोक्षेत अथ ध्यानम् अक्षस्रक्परशोपदेशोपदेशं बन्धनं शूलं पाशसुदर्शनैतदर्शनैप्रवालप्रभां सेवे महालक्ष्मी सरोजस्तां घंटाशूल नारायण विद्युद्धामन प्रभाम निर्घ्राणामनदात्मिकां शशिद्रान्दुकान्तनेन्द्राम्रे या कुण्डेन्दुजारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतरङ्गरप्रभृतिविरदेवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषराढ्या वः ॐ भूर्भुवः स्वः जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वत्यै नमः ध्यायामि नमस्कारं समर्पयामि ॐ भूर्भुवः स्वः जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वत्यै नमः विदेपनं चन्दनं समर्पयामि हरिद्रां कुङ्कुमं च समर्पयामि यथा नामपुष्पं तुलसीपत्रं च समर्पयामि जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वत्यै नमः धूपदीपौ परिकल्पयामि जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वत्यै नमः नैवेद्यार्थे रम्भाफलनैवेद्यं समर्पयामि ॐ प्राणाय स्वाहा ॐ वानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा नैवेद्यं समर्पयामि उत्तरापूर्णमस्तप्रक्षालं मुखप्रक्षालं समर्पयामि नमस्करोमि महिषग्नि महामाये चामुण्डे मुण्डमालिनी आयुरारोग्यमैश्वर्यं देहि नमोऽस्तुते या देवी स्तूयते नित्यं विविधैर्वेदपारगैः सामे वसतु जिह्वाग्रे मातृगाख्या सरस्वती जगदम्बा महालक्ष्मी परमेश्वरी सप्तशती पुस्तकाधिष्ठात्रे सरस्वत्यै नमः प्रार्थनां समर्पयामि नमस्करोमि अनेन कृतो पूजनेन सरस्वती श्रीजगदम्बा महालक्ष्मी परमेश्वरी प्रीयतां सरस्वती प्रीयतां नमोदत्सत् ब्रह्मार्पणस्तु ॐ हृदयं नाम ह्रीं अस्त्रायतदीबन्धः ॐ जय जगदम्ब उदयोस्तु श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः सगन्धेन्दुदुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिविरदेवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषराढ्या वः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमं वन्दे परमानन्दमाधवम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं सजयति सुन्दरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिवतमदाराशीन्नाशयति विघ्नानां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः हरये नमः हरये नमः हरये नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे व्यास उवाच पूर्वं श्रीर्षविदिं तत्र हिरण्यकशिपो सुतान्यकरोदं सुमहच्छायमपश्यत्पुरतस्तदा ददर्श बाणान् परान् नानाजातीयकांस्तदा गृध्रपक्षयुतांस्तीव्राञ्चिलाधौतान्मोज्ज्वलान् चिन्तयामास मनसा कस्य मे विशिखास्विहो ऋषीणामाश्रमे पुण्ये तीर्थे परमपावने एवं चिन्तयतानेन कृष्णाजिनधरौ मुनिः समुन्नतजटाभारौ दृष्टौ धर्मसुतौ ददा तयोरग्रे धृते शुभ्रे धनुषि लक्षणान्विते शार्ङ्गमाजगवञ्चैव तथा क्षय्यौ महेशुधि ध्यानस्थौ तौ महाभागौ नरनारायणावृषे दृष्ट्वा धर्मसुतौ तत्र दैत्यानामधिपस्तथा क्रोधरक्ते क्षणस्तौ तु प्रोवाचासुरपालकः किं भवद्भ्यां समारब्धो दम्भो धर्मविनाशनः न श्रुतं नैव दृष्टं हि संसारेऽस्मिन् कदापि हि
तपसश्चरणं तीव्रं तथा चापस्य धारणम् विरोधोऽयं युगे चाद्ये कथं सुक्तं कलिप्रियं ब्राह्मणस्य तपोयुक्तं तत्र किञ्चापधारणम् क्वजटाधारणं देहे क्वेषुधी च विडम्बनौ धर्मस्याचरणं युक्तं युवयोर्दिव्यभावयो व्यास उवाच इति रस्य वचश्रुत्वानरः प्रोवाच भारत का ते चिन्तात्र दैत्येन्द्र वृथा तपसि चावयो सामर्थ्ये सति यत् कुर्यात् तत् सम्पद्येत तस्य हि आवां कार्यद्वये मन्द समर्थौ लोकविश्रुतौ युद्धे तपसि सामर्थ्यं त्वं पुनः किं करिष्यसि गच्छ मार्गे यथा कामं कस्मादत्रपि गच्छसे ब्रह्मतेजो दुराराध्यं न त्वं वेद विमोहितः विप्रचर्चा न कर्तव्या प्राणिभिः सुखमीप्सुभिः प्रह्लाद उवाच तापसो मन्दबुद्धिस्थो मूर्षावां गर्वमोहितो मयि तिष्ठति दैत्येन्द्र धर्मसेतु प्रवर्तके न युक्तमेतत्तीर्थेऽस्मिन्न धर्माचरणं पुनः का शक्तिस्तव युद्धेऽस्ति दर्शयाद्य तपोधन व्यास उवाच तदा कर्णवचस्तस्य नरस्थं प्रत्युवाचः युद्धस्वाद्य मया सार्धं यदि ते मतिरीदृशी अद्य ते स्फोटयिष्यामि मूर्धानमसुराधम युद्धे श्रद्धा न ते पश्चात् भविष्यति कदाचन व्यास उवाच तन्निशम्य वचस्तस्य दैत्येन्द्रः कुपितस्तदा प्रह्लादो बलवानतरो प्रतिज्ञामारुरोह सहायेन केनाप्यायेन जेष्यामि तावुभावपि नरनारायणौ दान्ता वृषी तपि समन्वितौ व्यास उवाच इत्युक्त्वा वचनं दैत्यः प्रतिगृह्य शरासनम् आकृष्य तरसा चापं जाशब्दं चकारः नरोऽपि धनुरादाय शरांस्तीव्रान् शिलाशितान् मुमोच बहुशः क्रोधात् प्रह्लादो परिपार्थिव तान् दैत्यराजा तपसीय पुङ्गैः शिच्छेदबाणैः सरसा समेत्य समीक्ष छिन्नांश नरस्वदृष्टानन्यान् मुमोचाशुरुषान्वितो वै दैत्याधिपस्तानपि तीव्रवेगैश्चित्वा जना जघानोरसितं मुनीन्द्रं नरोपितं पञ्चभिराशुगैश्च क्रुद्धो हनद्दैत्यपतिं बाहुदेशे सैनरासुरास्तत्र तयोर्हि युद्धं द्रष्टुं विमानैर्गगनस्थिराश्च नरस्य वीर्यं यदि संसितस्य ते तुष्टुपुर्दैत्यपतेश्च भूयः वर्षदैत्याधिप आत्तचापः शिलीमुखानम्बुधरो यथापः आदाय शार्ङ्गधनुरप्रमेयं मुमोच बाणाञ्छित्तमे हेमपुङ्कान् बभूव युद्धन्तमुलन्तयोस्तु जयैषिणोः पार्थिवदेवदैत्ययोः ववर्षुराकाशपथे स्थितास्ते पुष्पाणि दिव्यानि प्रहृष्टचित्ताः चिगोपदैत्याधिपतिर्हरौ स मुमोच बाणानतितीव्रवेगान् चिच्छेदतान् धर्मसुतस्तुतीक्ष्णैर्धनुर्विमुक्तैरभिषिकैस्तदाशु ततो नारायणं बाणैः प्रह्लादश्चातिकर्षितैः ववर्षसुस्थितं वीरं धर्मपुत्रं सनातनं नारायणोऽपि तं वेगान् मुक्तैर्बाणैः शिलाशितैः तुतोतातीव पुरतो दैत्यानामधिपं स्थितं सन्निपातोऽम्बरे तत्र दिदृक्षूणां बभूवः देवानां दानवानां च कुर्वतां जयघोषणम् उभयो शरवर्षेण छादिते गगने तदा दिवापि रात्रिसदृशं बभूव तिमिरं महत ऊचुः परस्परं देवा दैत्याश्चातीव विस्मिताः अदृष्टपूर्वं युद्धं वै वर्तते दशुदारुणं देवर्षयोधगन्धर्वा यक्षकिन्नरपन्नगाः विद्याधराश्चारणाश्च विस्मयं परमय्यो नारदः पर्वतश्चैव प्रेक्षणार्थं स्थितौ मुनिः नारदः पर्वतं प्राहो निदृशं चाभवत्पुरा तारकासुरयुद्धं च तथा वृतरासुरस्य च मधुकैटभयोर्युद्धं हरिणा चेदृशं कृतं प्रह्लादः प्रबलः शूरो यस्मान्नारायणेन च करोति सदृशं युद्धं सिद्धेनाद्भुतकर्मणा व्यास उवाच दिने दिने तथा रात्रौ कृतवा पुनः पुनः चक्रतुः परमं युद्धं तौ तदा दैत्यतापसौ नारायणस्य चिच्छेद प्रह्लादस्य शरासनम् तरसैकेन बाणेन स चान्यद्धनुरादते नारायणस्तु तरसा मुक्तवान्यञ्च शिलीमुखम् तदैव मध्यतश्चापं चिच्छेद लघुहस्तकः छिन्नं छिन्नं पुनर्दैत्यो धनुरन्यत् समाददे नारायणस्तु चिच्छेद विशिखैराशुकोपितः छिन्ने धनुषि दैत्येन्द्रः परिघं तु समादते जघानं धर्मजं तूर्णं बाह्वोर्मध्येति कोपनः तमायान्तं सबलवान् मार्गणैर्नवभिर्मुनिः चिच्छेदपरिगङ्गोरं दशभिस्तमताडयतो गदामादय दैत्येन्द्रः सर्वासमयसमीं जानुदेशे जघानाशु देवन्नारायणं वृषा गदया चापि गिरिवत् संस्थितस्थिरमानसः धर्मपुत्रोऽति बलवान् मोचाशु शिलीमुखान् गदाञ्चिच्छेद भगवां सदा दैत्यपतेर्दृढः विस्मयं परमं जग्मुः प्रेक्षका गगने स्थिताः स तु शक्तिं समादाय प्रह्लादः परवीरः चिक्षेप
पठितरसा क्रुद्धो बलान् नारायणो रसे तामा पतन्तीं संवीक्ष्य बाणेनैकेन लीलया सप्तधा कृतवानाशु सप्तभेस्तं जगानः दिव्यवर्षधं चैव तद्युद्धं परमन्तयोः जातं विस्मयदं राजन् सर्वेषां तत्र चाश्रमे तदा जगामतरसा पीतवासाश्चतुर्भुजः प्रह्लादस्याश्रमं तत्र जगाम च गदाधरः चतुर्भुजो रमाकान्तो रथाङ्गधर पद्मभृतो दृष्ट्वा तमागतं तत्र हिरण्यकशिपो सुतः प्रणम्य परया भक्त्या प्राञ्जलिः प्रत्युवाचः प्रह्लादोवाचो देवदेव जगन्नाथ भक्तवत्सलमाधव कथं न जितवानाजावहमेतौ तपस्विनौ नारायण संग्रामस्तु मया देव कृतः पूर्णं शतं समाः सुराणां न जितौ कस्मादिति मे विस्मयो महान् विष्णुरुवाच सिद्धायुमो मदंशौ च विस्मयः कोत्र मारिष तापसौ न जितात्मानौ नरनारायणौ जितौ गच्छत्वं मिथुनं राजन् गुरुभक्तिं ममाचलां नाभ्यां गुरुविरोधत्वं तापसाभ्यां महामते व्यासोवाच इत्याज्ञप्तो दैत्यराजो निर्ययावसुरैः सह नरनारायणो भूयस्तपोयुक्तौ बभूवतु श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्राब्दमिदायं चतुर्दशसन्धे प्रह्लादनारायणयोः युद्धे विष्णोः आगमनवर्णनं नवमः जय जगदम्ब उदयोस्तु ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे जनमे जय उवाच सन्देहोऽयं महानतर पाराशर्यकथानकेन नरनारायणौ शान्तौ वैष्णवांशौ तपोधनौ तीर्थाश्रयौ सत्त्वयुक्तौ वन्याशनपरौ सदा धर्मपुत्रौ महात्मानौ तापसौ सत्यसंस्थितौ कथं रागसमायुक्तौ जातौ युद्धे परस्परं सङ्ग्रामं च कृतौ कस्मात् त्यक्त्वा तभिमनुत्तमा प्रह्लादेन समं पूर्णं दिव्यवर्षढदङ्गिल हित्वा शान्तिसुखं युद्धं कृतवन्तौ कथं मुनि कथं तौ चक्रतुर्युद्धं प्रह्लादेन समं मुने कथयस्व महाभागौ कारणं विग्रहस्य वै कामिनी कनकं कारणं विग्रहस्य वै युद्धबुद्धेः कथं जाता तयोश्च तद्विरक्तयोः तथाविधं तपस्तप्तं ताभ्याञ्च केन हेतुना मोहार्थं सुखभोगार्थं स्वर्गार्थं वा परन्तप कृतमत्युत्कटं ताभ्यां तपस्सर्वफलप्रदा मुनिभ्यां शान्तचित्ताभ्यां प्राप्तं किं फलमद्भुतं तपसा पीडितो देहः सङ्ग्रामेण पुनः पुनः दिव्यवर्षरतं पूर्णौ शर्मेण परिवीडितौ न राज्यार्थे धने वापि न दारेषु गृहेषु च किमर्थं तु कृतं युद्धं ताभ्यां तेन महात्मना निरीहः पुरुषः कस्मात् प्रकुर्याद्युद्धमीदृशम् दुःखदं सर्वथा देहे जानन् धर्मं सनातनं सुबुद्धिस्सुखदानीहो कर्माणि कुरुते सदा न दुःखदानि धर्मज्ञस्थितिरेषा सनातनी धर्मपुत्रौ हरेरंशौ सर्वज्ञौ सर्वभूषितौ कृतवन्तौ कथं युद्धं दुःखं धर्मविनाशकं त्यक्त्वा तव समाधीतं सुखारामं महत्फलम् संयुगं दारुणं कृष्ण नैव मूर्खोऽपि वाञ्छति श्रुतो मया ययातिस्तु च्युतः स्वर्गान् महीपतिः अहङ्कार भवान् पातितः पृथिवीतले यज्ञकृद्दानकर्ता च धार्मिकः पृथिवीपतिः शब्दोच्चारणमात्रेण पातितो वज्रपाणिना अहङ्कारमृते युद्धं न भवत्येव निश्चयः किं बलं तस्य युद्धस्य मुने पुण्यविनाशनं व्यास उवाच राजं संसारमूलं वि त्रिविधः परिकीर्तितः अहङ्कारस्य सर्वज्ञैर्मुनिभिर्धर्मनिश्चये सकतं मुनिना त्यक्तुं योग्यो देहभृता किल कारणेन विना कार्यं न भवत्येव निश्चयः तपोदानं तथा यज्ञाः सात्विकात् प्रभवन्ति ते राजसाद्वा महाभागो तामसात् कलहस्तथा क्रियास्वल्पापि राजेन्द्र नाहङ्कारं विना क्वचिदो शुभावाप्यशुभावापि प्रभवत्यपि निश्चयः अहङ्कारात् बन्धकारी नान्योऽस्ति जगति तले येनेदं रचितं विश्वं कथं तद्रहितं भवेत् ब्रह्मा रुद्रस्तथा विष्णोरहङ्कारयुतास्त्वमी अन्येषां चैव काकवार्ता मुनीनां वसुधाधिपो अहङ्कारावृतं विश्वं भ्रमति इदं चराचरम् पुनर्जन्म पुनर्मृत्युः सर्वं कर्मवशानुगं देवतिर्यं मनुष्याणां संसारेऽस्मिन् महीपते रथाङ्गपद सर्वार्थं भ्रमणं सर्वदा स्मृतं विष्णोरप्यवताराणां संख्यां जानाति कः पुमान् विततेऽस्मिन् संसारे उत्तमाधमयोनिषु नारायणो हरिः साक्षात् मात्स्यं वपुरुपाश्रितः कामठं सौकरं चैव नारसिंहं च वामनं युगे युगे जगन्नाथो वासुदेवो जनार्दनः अवतारान् संख्यातान् करोति विधियन्त्रितः वैवस्वते महाराज सप्तमे भगवान् हरिः मन्वन्तरेऽवतारान् वै चक्रे तान् शृणु तत्त्वतः भृगुशापान् महाराजो विष्णुर्देववरः प्रभुः अवताराननेकांस्तु अनेकांस्तु कृतवान् अखिलेश्वरः राजोवाच सन्देहोऽयं महाभागः हृदये मम जायते भृगुणा भगवान् विष्णुः कथं सप्तः पितामहो हरिणा च मुने तस्य विप्रियं किं कृतं मुने
यत्रोषाद्भृगुणाशब्दो विष्णोर्देव नमस्कृतः व्यासोवाच शृणुरादन् प्रवक्ष्यामि भृगोशापस्य कारणं पुरा कश्यपदयायादो हिरण्यकशपुरनृपः यदा तदा सुरैः सार्धं कृतं सख्यं परस्परं कृते सङ्ख्ये जगत्सर्वं व्याकुलं समजायत हते तस्मिन् नृपे राजा प्रह्लादः समजायत देवान् च पीडयामास प्रह्लादशत्रुकर्षणः सङ्ग्रामो ह्यभवद्घोरशक्रप्रह्लादयोस्तथा पूर्णं वर्षशतं राजन् लोकविस्मयकारकं देवैर्युद्धं कृतं चोग्रं प्रह्लादस्तु पराजितः निर्वेदं परमं प्राप्तो ज्ञात्वा धर्मं सनातनं विरोचनसुतमराज्ये प्रतिष्ठाप्य बलिनृपो जगामस तपस्तप्तुं पर्वते गन्धमादने प्राप्य राजं बलिश्रीमान् सुरैर्वैरञ्चकारः यतः परस्परं युद्धं जातं परमदारुणं ततः सुरैर्जिता दैत्या इन्द्रेणामित तेजसा विष्णुना च सहायेन राज्यभ्रष्टाः कृता नृपो ततः पराजिता दैत्याः काव्यस्य शरणं गताः किन्द्वन्नपुरुषे ब्रह्मन् साहाय्यन्न प्रतापवान् स्थातुं न शक्नुमो ह्यन्न प्रविशामो रसातलम् यदित्वन्न सहायोऽसि त्रातुं मन्त्रविदुत्तमो व्यासोवाच इत्युक्तसोऽब्रवीद्दैत्यान् काव्यः कारुणिको मुनिः मा भैष्ठधारयिष्यामि तेजसा स्वेन भोसुराः मन्त्रैः सदौषधीभिश्च साहाय्यं वत्सदैव हि करिष्यामि कृतोत्साहा भवन्तु विगतज्वराः व्यासोवाच ततस्ते निर्भया जाता दैत्याः काव्यस्य संशयात् देवैषु तस्य वृत्तान्तः सर्वैश्चारमुखात् किल तत्र सम्मन्त्रते देवा शक्रेण च परस्परम् मन्त्रं चक्रुस्सु संविघ्नाः काव्यमन्त्रप्रभावतः योद्धुं गच्छामहे तूर्णं यावन्नच्चावयन्ति वै प्रसह्ये अथवा षष्ठांशो पातालं प्रापयामहे दैत्यान् जग्मुस्ततो देवा संहृष्टा शस्त्रपाणयः जग्मुस्तान् विष्णुसहिता दानवान् हरिणोदिताः वध्यमानास्तु ते दैत्याः सन्त्रस्ता भयपीडिताः काव्यस्य शरणं जग्मु रक्ष रक्षेति चाब्रुवन् तान् चक्रपीडितान् दृष्ट्वा दैवैर्दैत्यान् महाबलान् मा भैष्टेति वच प्रह मन्त्रौषधिबलाद्विभुः दृष्ट्वा कायं सुरास्रवे त्यक्त्वा तान् प्रययोः किलो श्रीमद्देवी भागवते महापुराणे अष्टदाद्रामसंहितायां चतुर्दशस्कन्धे भृगुशापकारवर्णनं दशमहाजै जगदम्बौदयोस्तु ॐ ह्रीं क्लीं चामुण्डाय विजये व्यासोवाच तथागतेषु देवेषु काव्यस्तान् प्रत्युवाच ब्रह्मणा पूर्वमुक्तं यच्छृणुतबन्धानभोत्तमा दैत्यवधे युक्तो अनिश्यति जनार्दनः वाराहरूपं संस्थाय हिरण्याक्षो यथा हितः यथा नरसिंहरूपेण हिरण्यकशपुरहता तथा सर्वान् हृदोत्साहो हनिष्यति च नान्यथा न मे मन्त्रबलं सम्यक् प्रतिभाति यथा हरिं जेतुं सूयूयं समर्थास्थ मया त्रातासुरानथ तस्मात् कालं प्रतीक्षद्वङ्गियन्तं दानवोत्तमाः अहमद्य महादेवं मन्त्रार्थं प्रव्रजामि वै प्राप्य मन्त्रान् महादेवादागमिष्यामि साम्प्रतं युष्मभ्यं तान् प्रदास्यामि यया यथार्थं दानवोत्तमा दैत्य ऊचुः पराजिता कथं स्थातुं पृथिव्यां मुनिसत्तमो शक्ता भवामो भक्षक्ता भवामोऽप्यबलास्तावत्कालं प्रतीक्षिमो निहता बलिनः सर्वे केचित् शिष्टाश्च दानवाः नाद्युक्ताश्च सङ्ग्रामे स्थातुमेवं सुखावहाः शुक्र उवाच यावदहं मन्त्रविद्यामानयिष्यामि शङ्करात् तावद्भवद्विस्थातव्यं तपो युक्तैः शमान्वितैः सामदानादयः प्रोक्ता विद्वद्भिः समयोजिताः देशं कालं बलं वीरैर्ज्ञात्वा शक्तिं बलं बुधैः सेवाथ समये कार्या चतुॄणां शुभकाम्यया स्वशक्त्युपचये काले हन्तव्यास्ते मनीषिभिः तदाद्य विनयं कृत्वा सामपूर्वं छलेन वै तिष्ठविध्वंसनिकेतेषु मदागमनकाङ्क्षया प्राप्य मन्त्रा महादेवादागमिष्यामि दानवाः युध्यामहे पुनर्देवान् मन्त्रमास्ताय वै बलम् इत्युक्त्वाथ भृगुस्तेभ्यो जगामकृतनिश्चयः महादेवं महाराज मन्त्रार्थं मुनिसत्तमः दानवा प्रेषयामास प्रह्लादं सुरसन्निधौ सत्यवादिनमव्यग्रं सुराणां प्रत्यप्रदम् प्रह्लादस्तु सुरान् प्राह प्रश्रयामनतो नृपः असुरैः सहितस्तत्र वचनं नम्रतायुतम् न्यस्तशस्त्रा वयं सर्वे निस्सन्ताः तथैव च देवा सपश्चरिष्यामः संवृतावल्कलैर्युता प्रह्लादस्य वच श्रुत्वा सत्याभिव्यहर्तन्तु ततो देवान्यवर्तन्त विज्वरामुदिताश्च ते न्यस्तशस्त्रेषु दैत्येषु विनिवृत्ताः सदासुराः विश्रब्धाः स्वगृहान् गत्वा क्रीडासक्तासु संस्थिताः दैत्यादम्भं समालम्ब्य तापसास्तपि संयुताः कश्यपस्याश्रमे वासं चक्रोः काव्यागमेच्छया काव्यो गतवात कैलासं महादेवं प्रणम्य च उवाच विपुना पृष्टः किन्ते कार्यमिति प्रभुः मन्त्रानिच्छाम्यहं देव येन सन्ति बृहस्पतौ पराजयाय देवानां सुराणां जयाय च व्यास उवाच तच्छ्रुत्वा तस्य सर्वज्ञशङ्करशिवः चिन्तयामास मनसा किं कर्तव्यमतः परा श्रीशूद्रो ह्य बुद्ध्यासौ मन्त्रार्थमिह साम्प्रतं प्राप्तः काव्यो गुरुस्तेषां दैत्यानां विजय
विजयायतो रक्षणीया मया देवा इति सञ्चिन्त्य शङ्करः दुष्करं व्रतमत्यग्रन्थ बवाच महेश्वरः पूर्णं वर्षसहस्रन्दो कर्णधूममवाक्षिराः यदि कणधूममवाक्षिराः विष्णवे नमः यदि पास्यति वदन्ते ततो मन्त्रानवाप्स्यसि इत्युक्तोऽसौ प्रणम्येषं बाणमित्यब्रवीद्वचः व्रतं जराम्यहं देव त्वया ज्ञप्तः सुरेश्वर व्यासोवाच इत्युक्त्वा शङ्करं काव्यश्चकारव्रतमुत्तमं धूमपानरतः शान्तो मन्त्रार्थं कृतनिश्चयः ततो देवा परिज्ञाय काव्यं व्रतरतं तदा दैत्यादम्बरतांशैव बभूवरमन्त्रतत्पराः विचार्य मनसा सर्वे सङ्ग्रामायोद्यता नृपो ययुर्धृतायुधास्तत्र यत्र ते दानवोत्तमाः तानागतान् समीक्षात् सायुधान् दंशतां सता आसंस्ते भयसंविघ्ना दैत्या देवान् समन्तताः उद्वेदुस्सहसा ते वै सन्नद्धान् भयकर्षिताः अब्रुवन् वचनं तथ्यं ते देवान् बलदर्पितान् न्यस्तशस्त्रे भयवती आचार्ये व्रतमासते दत्त्वा भयं पुरा देवा सम्प्राप्तानो जिगांसया सत्यं वः क्व गतं देवा धर्मश्च श्रुतिनोदितः न्यस्तशस्त्रान् हन्तव्या भीताश्च शरणं गताः देवा ऊचुः भवद्विप्रेषितः काव्यो मन्त्रार्थं कुहकेन च तपो ज्ञातं युष्माकं तेन युध्याम एव हि सज्जा भवन्तो युद्धाय समरब्धाः शस्त्रपाणयः शत्रुश्छिद्रेण हन्तव्य एष धर्मः सनातनः व्यासोवाच तच्छ्रुतभावचनं दैत्या विचार्य च परस्परं पलायनपरा सर्वे निर्गता भज विबला शरणं दानवा जग्मुर्भीतास्ते कव्यमातरं दृष्ट्वानति सन्तप्तान् अभयं च ददावतो काव्यमातो वाचो न भेदव्यं भयं त्यजत दानवाः मत्सन्निधौ वर्तमानान्तं भीर्भवितुमर्हति तच्छ्रुत्वा वृदन्दित्या स्थितास्तत्र गतव्यथाः निरायुधा ह्यसम्भ्रान्तास्तत्राश्रमवरेसुराः नरणदेवास्तान् विद्रुमान् वीक्षो दानवांस्ते पदानुगाः अभिजग्म प्रसह्यैतानविचार्य बलाबलम् तत्रागतास्राः सर्वे हन्तुं दैत्यान् समुद्यताः वारिताः काव्यमात्रापि जघ्नुस्तानाः समश्रिताः हन्यमानान् सुरैर्दृष्ट्वा काव्यमाता तिवेपिता उवाच सर्वान् सन्निद्रां सपसा वै करोम्यहम् इत्युक्त्वा प्रेरिता निद्रा तानागत्य पपात च सेन्द्रा निद्रावशंयाता देवा मूकवदा स्थिताः इन्द्रनिद्राजितं दृष्ट्वा दीनं विष्णुरभाषत मान् त्वं प्रविशपतरन्ते नये त्वाञ्चासुरोत्तमो एवमुक्तस्ततो विष्णुं प्रविवेश पुरन्दरः निर्भयो गतनिद्रश्च बभूव हरिरक्षितः रक्षितं मरिणा दृष्ट्वा शकरं तत्र गतव्यतं काव्यमाता तत्र क्रुद्धा वचनं चेतमब्रवीत् भगवं स्वां भक्षयामि स विष्णुं वै तपोबलात् पश्यतां सर्वदेवानामीदृशं मे तपोबलम् व्यास उवाच इत्युक्तौ तु तदया देवो विष्णुवीवन्द्रौ योगविद्यया अभिभूतौ महात्मानौ सप्तौ तौ सम्बभूवतु विस्मितास्तु तदा देवा दृष्ट्वा तावति बाधितौ चक्रोः किल किला शब्दं ततस्ते दीनमानसाः क्रूशमानान् सुरान् दृष्ट्वा विष्णुं प्राह शचीपतिः विशेषेणाभिभूतोऽस्मि त्वत्तोऽहं मधुसूदनो जयेनां तथा विष्णो यावन्नौ न दहेत् प्रभो तपसा दर्पितान् दृष्टां मा विचारय माधवो इत्युक्तो भगवान् विष्णुशक्रेण प्रतितेन च चक्रं सस्मारतरसारणान् दत्त्वाथ माधवः स्मृतमात्रं तु सम्प्राप्तं चक्रं विष्णु वशानुगम दधार चकरे क्रुद्धो वधार्थं शक्रनोदितः गृहीत्वा तत्कृते चकरं शिरश्चिच्छेदनं वदाहता नृत्वा तदां शकरो मुनेदश्चाभवत् देवाश्चातीव सन्तुष्टा हरिं जय जयेति च तुष्टुपुर्मदिदाः सर्वे सञ्जाता विगतज्वराः इन्द्रविष्णौ तु सञ्जातौ तत्क्षणाद्यव्यथौ श्रीपदाच्छङ्कमानौ तु भृगो शापन्दुरत्यय श्रीमद्देवी भागवते महापुराणे अष्टादशायां द्वितायां चतुर्दशे शुक्रमातुः वधवर्णनं विष्णवे नमः एकादशोऽध्यायः जय जगदम्बौदयो सोमैं ह्रीं क्लीं चामुण्डाय विद्ये व्यास उवाच तन्द्रुष्ट्वा तु पदङ्गोरं चक्रोध भगवान् भृगो वेपमानोति दुःखार्थ प्रोवाच मधुसूदनं भृगुर्वाच अकृत्यन्ते कृतं विष्णो जगन्पापं महामते वधोऽयं विप्रजाताया मनसा कर्तुमक्षमः आख्यातस्त्वं च त्वगुणश्रुतो ब्रह्माचराजसः तथा तो तामसशम्भुर्विपरीतं कथं स्मृतं तामसस्त्वं कथं जातः कृतं कर्माति निन्दितम् अवध्यास्त्री त्वया विष्णो हता कस्मान् निरागता शपामि त्वां दुराचारं किमन्यत् प्रकरोमि ते विदुरोऽहं गतः पापो त्वयाहं शक्रकारणात् न शपेऽहं तथा शक्रं शपे त्वां मधुसूदनो तदाच्छलपरोऽसि त्वं कीटयोर्निर्दुराशयाः ये च त्वां सात्विकं प्राहुस्ते मूर्खा मुनयः किल तामसस्त्वं दुराचारप्रत्यक्षं मे जनार्दन अवतारा मृत्युलोके सन्तु मच्छापसम्भवाः प्रायो गर्भभवं दुःखं भुङ्क्ष्व पापाज्जनार्दन व्यास उवाच
ततस्तेनाथशापेन नष्टे धर्मे पुनः पुनः लोकस्य चैतार्थाय जायते मानुषेषु राजोवाच भृगुभार्या हता तत्र चक्रेणामित तेजसा गार्हस्थ्यञ्च पुनस्तस्य कथं जातं महात्मनः व्यास उवाच इति शप्त्वा हरिमृषात् तदादाय शिरस्त्वरन् काये संयोज्य तरसा भृगुप्रोवाच कार्यवित् अद्य त्वां विष्णुना देवी हतां सञ्जीवयाम्यहं यदि गृह्णो मया धर्मो ज्ञायते चरितोऽपि वा तेन सत्येन जीवेत यदि सत्यं ब्रवीम्यहं पश्यन्तु देवता सर्वे सर्वा मम तेजो बलं महत् अद्भिस्त्वां प्रोक्षसि ताभिर्जीवयामि तपोबलात् सत्यं शौचन्तया वेदा यदि मे तपसो बलाम् व्यास उवाच अद्भिः सम्प्रोक्षिता देवी सद्यः सञ्जीविता तदा उत्थिता परमप्रीता भृगोर्भार्या शुचिस्मिता ततस्तां सर्वभूतानि दृष्ट्वा सुप्तो स्थितामिव साधु साध्विति तन्तान्तो दृष्टुवः सर्वतो दिशाम् एवं सञ्जीविता तेन भृगुणा वरवर्णिनी विस्मयं परमं जग्मुरुदेवास्येन्द्राविलोक्य ततो इन्द्रसुरानथोवाच मुनिना जीविता सती काव्यस्तप्त्वा तपो घोरं किं करिष्यति मन्त्रवितो व्यास उवाच गता निद्रा सुरेन्द्रस्य देहे क्षेममभून्नृप स्मृत्वा काव्यस्य वृत्तान्तं मत्रार्थमतिदारुणम् विमृश्य मनसा शक्रो जयन्तीं ससुतां तदा उवाच कन्याञ्चार्वङ्गीं स्मितपूर्वमिदं वचः गच्छ पुत्री मया दत्ता काव्यायत्वं तपस्विने समाराधायत्वन्वङ्गीमुत्कृते त्वं वशं कुरु उपचारैर्मुनिं तस्तैस्तैः समाराध्य मनः प्रियैः भयं मे तरसा गत्वा हर तत्र वराश्रमे सा पितुर्वचनं श्रुत्वा तत्रागच्छन् मनोरमा तमपश्यद्विला विशालाक्षी पिबन्तं धूममाश्रमे तस्य देहं समालोक्य स्मृतवाक्यं पितुस्तदा कदलीदलमादाय वीजयामास तं मुनिं निर्मलं शीतलं वारे समानेय सुवासितं पानाय कल्पयामास भक्त्या परमया लघु छायां वस्त्रातपत्रेण भास्करे मध्यगे सति रचयामास तन्वङ्गी स्वयं धर्मे स्थिता सती फलान्याये दिव्यानि पक्वानि मधुराणि च मुमोचाग्रे मुने तस्य भक्षार्थं विहितानि च उषाः प्रादेशमात्रा हि दुरिता शुकसन्निभाः दधाराग्रेथ पुष्पाणि नित्यकर्मसमृद्धये निद्रारथं कल्पयामास संस्तरं पल्लवान्वितं तस्मिन् मुनो जातरस्ता चकारव्यजनं शनैः भावभावादिकं किञ्चिद्विकारजननं च तद न चकार जयन्ती सा शापभीता मुनेस्तदा स्तुतिं चकारतनवङ्गी गीर्भिस्तस्य महात्मनः सुभाषिण्यनुकूलाभिप्रीतिकर्तृभिरप्युतो प्रवृद्धे जलमादाय दधारा चमनाय च मनोनुकूलं सततं कुर्वन्ती व्यचरत्तदा इन्द्रोऽपि सेवकां तत्रो प्रेषयामास चातुरः प्रवृत्त्यन्यातु कामोदो मुने तत्सरिदात्मनः एवं बहूनि वर्षाणि परिचर्यापरा भवतो निर्विकाराजितक्रोधा ब्रह्मचर्यपरा सती पूर्णे वर्षसहस्रे तु परिदृष्टो महेश्वरः वरेण छन्दयामास काव्यं प्रीतमनाहरः ईश्वर उवाच यच्च किञ्चिदपि ब्रह्मन् विद्यते भृगुनन्दन प्रतिपश्यसि सद् यत्सर्वं यच्च वाक्यन्न कस्यचित् वाच्यन्न कस्यचित् सर्वाभिभावकत्वेन भविष्यसि न संशयः अवद्य सर्वभूतानां प्रदेशश्च द्विजोत्तमः व्यास उवाच एवं दत्तवावराञ्छम्भुस्तत्रैवान्तरधीयत काव्यस्तामतसंवीक्ष जयन्तीं वाक्यमब्रवीत् क्षोणी ब्रूहि किन्ते चिकीर्षितं किमर्थमिह सम्प्राप्ता कार्यं वद वरोरुमे किं वाञ्छसि करोम्यद्य दुष्करं चेत् सुलोचने प्रीतोऽस्मि त्वत्कृतेनाद्य वरं वरय सुव्रते ततः साधु मुनिं प्राहो जयन्ती मुदितानना चिकीर्षितं मे भगवांस्तपसा ज्ञातुमर्हसि शुक्र उवाच ज्ञातं मया तथापि त्वं ब्रूहि यन्मनसे स्थितं करोमि सर्वथा भद्रं प्रीतोऽस्मि परिचर्यया नारायण जयन्त्युवाच शक्रस्याहं सुधा ब्रह्मन् पित्रा तुभ्यं समर्पिता जयन्ती नाम दशाहं जयन्ता वरजामुने सकामास्मि त्वयि विभो वाञ्छितं कुरु मेऽधुना रंसे त्वया महाभाग धर्मतः प्रीतिपूर्वकम् शुक्र उवाच मया सह त्वं शुश्रोणे दशवर्षाणि भामिने सर्वैर्भूतैर्दृशा च रस्वमे रमस्वे हजदृक्षया व्यास उवाच एवमुक्त्वा गृहं गत्वा जयन्त्याः पाणिमुद्वहन् तया सह वसद्देव्या दशवर्षाणि भार्गवः नारायण अदृश्य सर्वभूतानां मायया संवृतं प्रभुः दैत्यास्तमागतं श्रुतवाकृतार्थं मन्त्रसंयुतम् अभिजग्मुर्गृहे तस्य मुदितास्ते दिदृक्षवः नापश्यन् रममाणन्ते जयन्त्या सह संयुतम् तदा विमनसः सर्वे जाता भग्नोद्यमाश्चते चिन्तापरातिदीनाश्च वीक्षमाणा पुनः पुनः अदृष्ट्वा तन्तु संवृत्तं प्रतिजग्मुर्यथागतं
स्वगृहान् दैत्यवर्यास्ते चिन्ताविष्टा भयातुराः रममानन्दता ज्ञात्वा शक्रः प्रोवाच तं गुरुं बृहस्पतिं महाभागं किं कर्तव्यमिति वक्परम् गच्छाद्य दानवान् ब्रह्मन्मायया त्वं प्रलोभय अस्माकं गुरुकार्यं त्वं बुद्ध्या सञ्चिन्त्यमानदो तच्छ्रुत्वा वचनं काव्यं रममाणं सुसंवृतं ज्ञात्वा तद्रूपमास्थाय दैत्यान् प्रतिजयौ गुरुः गत्वा तत्रातिभक्त्यासौ दानवान् समुपाभयत आगतास्ते सुराः सर्वे ददृशुः काव्यमग्रतः प्रणम्य संसदाः सर्वे काव्यं मत्वातिमोहिताः न विदुस्ते गुरोर्मायां काव्यरूपविभाविनी तानुवाच गुरुः काव्यरूपः प्रच्छन्नमाया स्वागतं मम याञ्चानां प्राप्तोऽहं वो विहिताय वै अहं वो बोधयिष्यामि विद्यां प्राप्ता ममाया तपसा तोषितः शम्भुर्युष्मत्कल्याणहेतवे तच्छ्रुत्वा प्रीतमनसो जातास्ते दानवोत्तमाः कृतकार्यं गुरुं मत्वा जहृषुस्ते विमोहिताः प्रणेमुस्ते युधा मुदा युक्ता निरातङ्का गतव्यथाः देवेभ्य च भजन् त्यक्त्वा तस्तु सर्वे निरामया श्रीमद्देवी भागवते महापुराणे अष्टादशसाधरां चतुर्दशन्दे जयन्त्या शुक्रसहवासवर्णनं द्वादशः जय जगदम्ब उदयोस्तु ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे राजोवाच किं कृतं गुरुणा पश्चात् गुरुरूपेण वर्तता छलेनैव हि दैत्यानां पौरोहित्येन धीमता गुरुस्वराणामनिशं सर्वविद्यानिधिस्तदा सुतोऽङ्गिरस एवासौ स कथं छलकृन्मुनिः धर्मशास्त्रेषु द्रव्येषु सत्यं धर्मस्य कारणं कथितं मुनिभिर्येन परमात्मापि लभ्यते वाचस्पतिस्तथा मिथ्या वक्ता चेद्दानवान् प्रति कस्सत्यवक्ता संसारे भविष्यति गृहाश्रमी आहारादरिकं भोज्यं ब्रह्माण्डविभवेपिनो तदर्थं मुनयो मिथ्या प्रवर्तन्ते कथं मुने शब्दप्रमाणमुच्छेदं शिष्टाभावे गतं न किं छलकर्म प्रवृत्ते वा विगीतत्वं गुरौ कथम् देवाः सत्त्वसमुद्भूता राजसा मानवाः स्मृताः तिर्यञ्जस्तामदा प्रोक्ता उत्पत्तौ मुनिभिः किल अमराणां गुरुः साक्षात् मिथ्यावादी स्वयं यदि तदा कस्सत्यवक्ता स्याद्राजसस्तामसः पुनः वस्तुतस्तस्य धर्मस्य सन्देहोऽयं ममात्मनः कागतिः सर्वजन्तूनां मिथ्याभूते जगदरये हरिर्ब्रह्मा शचीकान्तस्तथान्ये सुरसत्तमाः सर्वे छलविदो दक्षा मनुष्याणां च का कथा कामक्रोधाभिसन्तप्ता लोभो भरतचेतसः छले दक्षा सुरा सर्वे मुनयश्च तपोधना वसिष्ठो वामदेवश्च विश्वामित्रो गुरुस्तदा एते पापरताः कात्रो गतिर्धर्मस्य मानदो इन्द्रोगलिष्ठन्द्रमा वेदा परताराभिलम्पटाः आर्यत्वं भुवनेष्वेषु चित्रं कुदरमुनेवतो वचनङ्गस्य मन्तव्यम् उपदेशो धिया नघो सर्वे लोभाभिभूतास्ते देवाश्च मुनयस्तदा व्यास उवाच किं विष्णु किं शुभो ब्रह्मा मघवा किं बृहस्पतिः देहवान् भगवद्देव विकारैः संयुतः सदा रागे विष्णुशिवो रागे ब्रह्मापि रागसंयुतः रागवान् किमकृत्यं वै न करोति नराधिप रागवानपि चातुर्याद्विदेह इव लक्ष्यते सम्प्राप्ते सङ्कटे सोऽपि गुणैः सम्बाध्यते किल कारणाद्रहितं कार्यं कथं भवितुमर्हति ब्रह्मादीनां च सर्वेषां गुणा एव हि कारणं पञ्चविंशत्समुद्भूता देहास्तेषां न चान्यथा काले मरणधर्मास्य सन्देहः कोऽत्र ते नृपो परोपदेशविस्पष्टं शिष्टाः सर्वे भवन्ति च विलुप्तिर्ह्यविशेषेण स्वकार्ये समुपस्थिते कामक्रोधस्तथा लोभद्रोहाहङ्कारमत्सराः देहवान् कः परित्यक्तुमीशो भवति दात्मनः संसारोऽयं महाराज सदैवै वं विदस्मृतः नान्यथा प्रभवत्येव शुभाशुभमयः किल कदाचित् भगवान् विष्णुस्तपश्चरति दारुणं कदाचित् विविधान्यज्ञानवितनोति सुरादिभः कदाचित् समारङ्गो रञ्जितः परमेश्वरः रमते किल वैकुण्ठे तद्वशस्तरुणो विभुः कदाचित् दानवैः सार्धं युद्धं परमदारुणम् करोति करुणासिन्धुस्तद्बाणापीडितो वृषं कदाचित् जयमाप्नोति दैवात् सोऽपि पराजयम् सुखदुःखाभिभूतोऽसौ भवत्येव न संशयः शेते शेते कदाचिद् वै योगनिद्रा समावृतः काले जागरति विश्वात्मा स्वभावप्रतिबोधितः सर्वो ब्रह्म हरिष्येति इन्द्राध्याये सुराः सदा मुनयश्च मुनिर्गमाणैः स्वायुषो विचरन्ति निशावसाने सञ्जातो जगत्स्थावरजङ्गमम् म्रियते नात्र सन्देहो नृप किञ्चित् कदापि च स्वायुषेन्ते पद्मजाद्याः क्षयं रक्षन्ति पार्थिवो प्रभवन्ति पुनर्विष्णुर्हरशक्रादयः सुराः तस्मात् कामादिकान् भावान् देहवान् प्रतिपद्यते नात्र ते विस्मयः कार्यः कदाचिदपि पार्थिवो संसारो जन्तु सन्दिग्धः कामक्रोधादिभिर्नृपो दुर्लभस्तद्विनिर्मुक्तः पुरुषः
परमार्थविदो यो बिभेतिः संसारे सदारान्न करोत्यपि विमुक्तः सर्वसङ्गेभ्यो विचरत्यपि शङ्कितः तस्मात् बृहस्पतेर्भार्या शशेना लम्बिता पुनः गुरुणा लम्बिता भार्या तथा भ्रातुर्यवीयसः एवं संसारचक्रेऽस्मिन् रागलोभादिभिर्वृतः गारस्थञ्च समास्थाय कथं मुक्तो भवेन्न मुक्तो भवेन्नरः तस्मात् सर्वप्रयत्नेन हित्वा संसारसारदा आराधयेन् महेशानीं सच्चिदानन्दरूपिणीं तन्मायागुणतश्छन्नं जगदेतच्चराचरम् भ्रमत्युन्मत्तवत्सर्वं मतिरामत्तवनृप तस्य आराधनेनैव गुणान् सर्वान् विवृद्य च मुक्तिं भजेतमतिमान्नान्यः पन्था स्थितः परः आराधिता महेशानी न यावत् कुरुते कृपां तावत् भवेत् सुखं कस्मात् कोऽन्योऽस्ति यासुतः करुणासागरा मेधां भजेत् तस्मात् मायया यस्यास्तु भजनेन इव जीवन्मुक्तत्वमश्नुते मानुष्यं दुर्लभं प्राप्य सेविता न महेश्वरी निःश्रेणिकागरात् पतिता अध इत्येव विद्महे अहङ्कारावृतं विश्वं गुणत्रयसमन्वितम् असत्येनापि सम्बद्धं मुच्यते कथमन्यथा हित्वा सर्वं ददः सर्वैः संसेव्या भुवनेश्वरी राजोवाच किं कृतं करुणा तत्र काव्यरूपधरेण च कदा शुक्रसमायातस्तन्मे ब्रूहि पितामहो व्यास उवाच शृणुराजन् प्रवक्ष्यामि यत्कृतं गुरुणा तदा कृत्वा काव्यस्वरूपं च प्रच्छन्नेन महात्मना गुरुणा बोधिता दैत्यामथवा काव्यं सुखं गुरुं विश्वासं परमं कृत्वा बभूवस्तन्मया सदा विद्यार्थं शरणं प्राप्ता भृगं मत्वातिमोहिताः गुरुणा विप्रलब्धास्ते लोभात् को वा न मुह्यति 10 वर्षात्मके काले सम्पूर्णसमये तदा च जन्त्या स क्रीडित्वा काव्यो याञ्चान्य चिन्तयत् आशयाममार्गन्धे पश्यन्तः संस्थिताः किल गत्वा तान्वये प्रपश्येऽहं याज्यान्नति भयातुरान् नारायणमादेवेभ्यो भजन्तेषां मद्भक्तानां भवेदिति सञ्चिन्त्य बुद्धिमान् सा च जयन्ती मृत्युवाचः देवानेवोपसंयान्ते पुत्रा मे चारुलोचने समयस्तेद्य सम्पूर्णो जातो यन्दशवार्षिकः तस्मात् गच्छाम्यहं देवी दृष्टयाज्ञान् सुमद्य मे पुनरेवागमिष्यामि तावान्तिकमनुद्रुतः तथेति तमुवाचाथ जयन्ती धर्मवित्तमा यथेष्टं गच्छ धर्मज्ञ न ते धर्मं विलोपये तच्छ्रुत्वा वचनं काव्यो जगामद्वरितस्ततः अपश्यद्दानवानां च पार्श्वे वाचस्पतिं तदा छद्मरूपधरं सौम्यं बोधयन्तं छलेन तान् जैनं धर्मं कृतं स्वेन यज्ञनिन्दापरं तथा भूदेवरिभवत्सत्यं ब्रवीमि भवतां मितम् अहिंसा परमो धर्मो हन्तव्यो ह्यातयायिनः द्विजैर्भोगरतैर्दिवेदे दर्शितं हिंसनं पशोः जिह्वास्वादपरैः काममहिंसैव परामता एवं विधानि वाक्यानि वेदशास्त्रपराणि च ब्रुवाणं गुरुमाकर्ण्य विस्मृतोऽसौ भृगौ सुतः चिन्तयामास मनसा मम द्वेषो गुरुः किल वञ्चिता किल धूर्तेन याज्यामे नात्र संशयः धिग्धो धिग्लोभं पापबीजं वै नरकद्वारमूर्णितं गुरुरभ्यनृतं ब्रूते प्रेरितो येन पाप्मना प्रमाणं वचनं यस्य सोऽपि पाखण्डधारका गुरुसुराणां सर्वेषां धर्मशास्त्रप्रवर्तकः किं किन्न लभेते लोभान् मलिनीकृतमानसः अन्योऽपि गुरुरप्येवं जातः पाखण्डपण्डितः शैलूषचेष्टितं सर्वं परिगृह्य द्विजोत्तमः श्रीमद्देवी भागवते महापुराणे पारमहंस्यां वञ्चयत्यति सम्मूढान् दैत्यान्याज्यान् ममाप्यसौ श्रीमद्देवी भागवते महापुराणे पारमहंस्यां शुक्ररूपेण गुरुणा दैत्यवञ्चनावर्णनम् 13ओऽध्यायः जय जगदम्बोऽस्तुं क्लीं चामुण्डाय विच्चे व्यास उवाच इति सञ्चिन्त्य मनसा तनुवाच हसन्निव वञ्चिता मद्रूपेण दैत्या किं गुरुणा किल अहं काव्यो गुरुश्चायं देवकार्यप्रसादकः अनेन वञ्चिता यूयं मद्याज्यानात्र संशयः नाश्रतत्वं वचोऽस्यार्यादाम्बिकोऽयं मता कृतिः अनुगच्छतमायाज्या सजतेनं बृहस्पतिम् इत्याकर्णवचस्य दृष्ट्वा तौ सदृशौ पुनः विस्मयं परमं जग्मुः काव्योऽयमिति निश्चिताः सा तान् वीक्षतु सम्भ्रातान् गुरुवाक्यमुवाच गुरुर्वो वञ्चयन्तेव मद्रूपोऽयं बृहस्पतिः प्राप्तो वञ्चयितुं युष्मान् देवकार्यार्थसिद्धये मा विश्वासं वचस्तस्य कुरुध्वं दैत्यसत्तमा प्राप्ता विद्या मया शम्भोर्युष्मान् अध्यापयामि तां देवेभ्यो विजयन्नूनं करिष्यामि न संशयः इति श्रुत्वा गुरोर्वाक्यं काव्यरूपधरस्य ते विश्वासं परमं जग्मुः काव्योऽयमिति निश्चयात् काव्येन बहुधा तत्र बोधिता किल दानवाः बबूधुर्न गुरोर्माया मोहिता कालपर्यता एवं ते निश्चयं कृत्वा ततो भार्गवमब्रुवन् अयं गुरुर्नौ धर्मात्मा बुद्धिदश्च हिते रतः 10 वर्षाणि सततोमयं न शास्ति भार्गवः गच्छध्वं कुह को भासेनास्माकं गुरुरप्युत इत्युक्त्वा भार्गवमूढा निर्भर्स्य च पुनः पुनः जगृहस्तं गुरुं प्रीत्या प्रणिपत्याभिवाद्य च काव्यस्तु तन्मया दृष्ट्वा च कोपातशाप च दैत्यान् विबोधितान् मत्वा गुरुणा चातिवञ्चितान् यस्मान्मया बोधिता वै गृह्णीयुर्न च मे वचः तस्मात् प्रज्ञष्टसंज्ञा वै
पराभव ममाप्सतो मदवज्ञाफलं कामं स्वल्पे कालेशवाप्सतो तदा सकपटं सर्वं परिज्ञातं भविष्यति। व्यासोवाच इत्युक्त्वा सौ जगामाशो भार्गवः क्रोधसंयुतः बृहस्पतिर्मुदं प्राप्य तस्थौ तत्र समाहितः। ततः शब्दान् गुरुर्ज्ञात्वा दैत्यांसान् भार्गवेण हि जगामतरसा त्यक्त्वा स्वरूपं स्वं विधाय च। ततोवाच तदा शुक्रं कृतं कार्यं मया ध्रुवं सप्ताः शुक्रेण ते दैत्या मया त्यक्ताः पुनः किलो। निराधारा कृता नूनैरध्वं सुरसत्तमाः सङ्ग्रामार्थं महाभागो शापदग्धा मया कृताः। इति श्रुत्वा गुरोर्वाक्यं मघवामुदमाप्तवान् जरुषोश्च सुराः सर्वे प्रतिपूज्य बृहस्पतिं। सङ्ग्रामाय मतिं चक्रुः संविचार्यमितः पुनः निर्ययुर्मिलिताः सर्वे दानवाभिमुखाः सुराः। असुरान् मुद्यतान् ज्ञात्वा कृतोद्योगान् महाबलान् अन्तरितं गुरुञ्चैव बभूवश्चिन्तयान्विताः। परस्परमतो जुस्ते मोहिताः तस्य मायया सम्प्रसाद्यो महात्मा च जातोऽसौ हृष्टमानसः। वञ्चयित्वा गतः पापो गुरुः कपटपण्डितः भ्रातृस्त्रीलम्बनः प्रायो मलिनोऽन्तर्बहिःशुचिः। किं कुर्मः क्व च गच्छामः कथं काव्यं प्रकोपितं कुर्वीमहि सहायार्थं प्रसन्नं हृष्टमानसम्। इति सञ्चिन्त्यते सर्वे मिलिता भयकम्पिताः प्रह्लादं पुरतः कृत्वा जग्मुस्ते भार्गवं पुनः। प्रणेमश्चरणौ तस्य मुनेर्मौनव्रतः सदा भार्गवस्तानुवाचाथो रोषसंरक्तलोचनः। मया प्रबोधिता यूयं मोहिता गुरुमायया न गृहीतं वचो योग्यं तदा याज्जाहितं शुचि। तदा अवगणितश्चाहं भवद्विस्तदृशन्मुखतैः प्राप्तन्नूनं मदोन्मत्तैर्ममावमानजं बलम्। तत्र प्राप्तं नूनं मदोन्मत्तैर्ममावमानजं बलं तत्र गच्छत सद्भ्रष्टा यत्रासौ कपटाकृति वञ्चकः सुरकार्यार्थीनां तद्वद्धि वञ्चकः। व्यास उवाच एवं ब्रुवन्तं शुक्रन्तु वाक्सन्दिग्धया गिरा वाक्यसन्दिग्धया गिरा प्रह्लादस्तन्तदोवाच गृहीत्वा चरणौ तथा। प्रह्लादोवाच भार्गवाद्य समायातान्याज्यान् स्वांस्तथा तुरान् त्यक्तुन्नारतिर्वज्ञ त्वद्धितांस्तनयान्निसानः। गते द्वैतमन्त्रार्थं शैलूषेण दुरात्मना त्वद्वेषमधुरालापैर्वयं तेन प्रवञ्चिताः। अज्ञानकृतदोषेण नैव गुप्यति शान्तिमान् सर्वज्ञस्तं विजानासि चित्तन्नः प्रवणन् त्वयि ज्ञात्वा तमस्तपदा भावन्ति च कोपं महामते ब्रुवन्ति मुनयः सर्वे क्षणकोपा हि साधवः। जलं स्वभावतः शीतं वह्न्यातपसमागमात् भवत्युष्णं योगाच्च शीतत्वमनुगच्छति। क्रोधश्चाण्डालरूपो वै त्यक्तव्यः सर्वथा बुधैः तस्माद्रोषं परित्यज्य प्रसादं गुरुसुव्रत। यदि न त्यजसि क्रोधं त्यजस्यस्मान् सुदुःखितान् त्वया त्यक्ता महाभागो गमिष्यामोरसातलम्। व्यास उवाच प्रह्लादस्य वचदृत्वा भार्गवो ज्ञानचक्षुषा विलोक्य समना भूत्वा दानवाजः सन्निव न वेतव्यं न गन्तव्यं दानवारसातलं रक्षयिष्यामि वो याज्ञान् मन्त्रैरवितथैः किल। हितं सत्यं प्रवीम्यद्य शृणुवन्तनुनिश्चयं वचनं मम धर्मन्यासतं यद्ब्रह्मणः पुरा। अवश्यं भाविनो भावाः प्रभवन्ति शुभाशुभाः दैवन्न चान्निधा कर्तुं क्षमः कोऽपि धरातले। अद्यमन्तबलायोऽयं कालयोगात् संशयं देवैर्हृता सकृज्जापि पातालं प्रतिवत्स्यतो। प्राप्तः पर्यायकालो इति ब्रह्माभ्यभाषत भुक्तं राज्यं भवद्विश्वपूर्णं सर्वं समृद्धिमतो। युगानदशपूर्णानि देवानाक्रम्य मूर्धने दैवयोगाच्च युष्माभिर्भुक्तं त्रैलोक्यमूर्जितम्। सावर्णिके मनो राज्यं पुनस्तत्तु भविष्यति पौत्रैस्त्रैलोक्यविजयी राज्यं प्राप्स्यति ते बलिः। यदा वामनरूपेण रतं देवेन विष्णुना तदैव च भवत्प्रौत्रः पुक्तो देवेन विष्णुना। रतं येन बलं राज्यं देववाञ्छार्थसिद्धये त्वमिन्द्रो भविता चाग्रे स्थिते सावर्णिके मनौ। भार्गव उवाच इत्युक्तो हरिणापौत्रस्तव प्रह्लादसाम्प्रतम् अदृश्य सर्वभूतानां गुप्तशरति भीतवत्। एकदा वासवेनासौ बलिर्गरदभरूपभाको शून्ये गृहे स्थितः कामं भयभीतश्च दक्रतो। पृष्टश्च बोधातेन वासवेन बलिर्ददा किमर्थङ्गार्धवं रूपं कृतवान् दैत्यपुङ्गव। भोक्ता त्वं सर्वलोकस्य दैत्यानां च प्रशासदा न लज्जाखररूपेण तव राक्षससत्तम तस्य तद्वचनं श्रुत्वा दैत्यराजो बलिस्तदा। प्रोवाच वचनं शक्रं गोत्रशोकशतकृतो यथा विष्णुर्महातेजा मत्स्यकच्छपदाङ्गतः। तथाहं खररूपेण संस्थितः कालयोगतः तथा त्वं कमलेन संस्थितो ब्रह्मत्या। पीडितशरथा यद्यसितोऽहं खररूपदृगो दैवादेन सखिं दुःखं सुखं पाकशासनम्। कालः करोति वै नूनं यदिच्छति तथा यथा भार्गवाच इति तौ
बलिदेवेशौ कृत्वा संविदमुत्तमान् प्रबोधं प्रापदकामं यथा स्थानं च जग्मधो इत्येतत्ते समाख्याता मया दैवबलिष्ठता दैवाधीनं जगत् सर्वं सदैवासुरमानुषं श्रीमद्भागवते महापुराणे पारमितां संहितायां चतुर्दशस्कन्धे प्रह्लादेन शुक्रकोपसान्त्वनं चतुर्दशोऽध्यायः। जय जगदम्ब उदयोस्तु व्यासोवाच इति दशवचदृत्वा भार्गवस्य महात्मनः प्रह्लादस्य संहृष्टो बभूव नृपनन्दनः ज्ञात्वा दैवं बलिष्ठं च प्रह्लादस्तानुवाच कृतेऽपि युद्धेन जये भविष्यति कदाचन कृतेऽपि युद्धेन जयो भविष्यति कदाचन तथा तेजैन प्रोजुर्दानवा मदगर्विताः संग्रामस्तु प्रकर्तव्यो दैवं किन्न विदामहे निरुद्यमानां दैवं हे प्रधानमसुराधिप केन दृष्टं को वा दृष्टं कीदृशं केन निर्मितं तस्माद्युद्धं करिष्यामो बलमास्ताय साम्प्रतं भवाग्रे दैत्यपर्यत्वं सर्वज्ञोऽसि महामते इत्युक्तस्तैतदा राजन् प्रह्लादः प्रबलारिहा सेनानिश्च तदा भूत्वा देवान् युद्धे समावयतो देवि तत्रासुरान् दृष्ट्वा सङ्ग्रामे समुपस्थितान् सर्वे सम्प्रतसंवारा देवास्तान् समदोदयान् सङ्ग्रामस्तु तदा घोरशक्रप्रौहादयोरभूत् पूर्णं वर्षशतं तत्र मुनीनां विस्मयावहः वर्तमाने महायुद्धे शुक्रेण प्रतिपालिताः जयमाप सदा दैत्या प्रह्लादप्रमुखा नृपो तदैवेन्द्रो गुरोर्वाक्यात् सर्वदुःखविनाशिनीं संसारमनसा देवीं मुक्तिदां परमां शिवाम् इन्द्रोवाच जय देवी महामाये शूलधारिणि चाम्बिके शङ्खचक्रगदापद्मा खड्गहस्ते भयप्रदे नमस्ते भुवनेशाने शक्तिदर्शननायिके दशतत्त्वात्मिके मातर्महाबिन्दुस्वरूपिणी महाकुण्डलिनी रूपे सच्चिदानन्दरूपिणी प्राणाग्निहोत्रविद्येते नमो दीपशिखात्मिके शुकात्मजे पञ्चकोशान्तरगते उच्चब्रह्मस्वरूपिणी आनन्दकलिके मातः सर्वोपनिषदर्चिते कित्वा श्लोक पंचकोशांतर्गते पुच्छ ब्रह्मस्वरूपिणी मातकलिते मातः सर्वोपनिषदर्चिते मातप्रसीद सुमुखी भवहि न सत्वां राजस्वनो जननि दैत्यपराजितान् वै त्वन्देवि न शरणदा भुवने प्रमाणा शक्ता च दुःखशमने किल वीर्ययुक्ते ध्यायन्ति येऽपि सुखिनो नितरां भवन्ति दुःखान्विता विगतशोकभयास्तथान्ये मोक्षार्थिनो विगतमानविमुक्तसङ्गाः संसारवारिधिजलं प्रतरन्ति सन्तः त्वन्देवि विश्वजननी प्रभितप्रभावा संरक्षणार्थमुदितार्त्यरप्रतापा संहरतु मे दरकिलं किल कालरूपा को वेत्ति तेऽम्ब जरितन्दनु मन्दबुद्धि ब्रह्मा हरिदश्वरथो हरिश्च इन्द्रो यमोऽथ वरुणोऽग्निसमीरणौ च ज्ञातुं क्षमानमुनयोऽपि महानुभावा यस्या प्रभावमतुलं निगमागमाश्च धन्याश्च एव तव भक्तिपरा महान्तः संसारदुःखरहिता सुखसिन्धुमग्नाः ये भक्तिभावरहिता न कदापि दुःखां बोधिञ्जनिक्षयतरङ्गमुपेतरन्ति ये बीजमानाः सितचामरैश्च क्रीडन्ति धन्याः शिबिकाधिरूढाः तैः पूजिता त्वं किल पूर्वदेहे नानोपहारैरिति चिन्तयामि ये पूज्यमाना वरवारणस्था विलासिनी वृन्दविलासयुक्ताः सामन्तकैः शोभनतैर्व्रजन्ति मन्ये हितैस्तं किल पूजितासि व्यासोवाच एवं सुता भगमघवता देवी विश्वेश्वरी तदा प्रादुर्बभूवतरसा सिंहारूढा चतुर्भुजा शङ्खचक्रगदा पद्मां त्रिपुरतिचारुलोचना रक्ताम्बरधरा देवी दिव्यमाल्यविभूषणा तानुवाच सुरान् देवी प्रसन्नवदना गिरा भयं त्यजन्तु भो देवाः संविधास्ये किलाधुना इत्युक्ता सा तथा देवी सिंहारूढातिसुन्दरी जगामतरसा तत्र यत्र दैत्यामदान्विता प्रह्लादप्रमुखाः सर्वे दृष्ट्वा देवीं पुरस्थिताम् ऊचुः परस्परं भीताः किं कर्तव्यमितस्तदा देवन्नारायणं चात्र सम्प्राप्ता चण्डिका किल महिषान्तकरी नूनं चण्डमुण्डविनाशिनी निहनिष्यति नः सर्वान् अम्बिका नात्र संशयः वक्रदृष्ट्या यया पूर्वं निहतौ मधुकैटभौ एवं चिन्तातुरान्वीक्ष्य प्रह्लादस्थानवाचः योद्धव्यन्नाथकन्तव्यं बलाय यदा नवोत्तमा नमुचिस्तानुवाचाथ पलायनपरानिहो हनिष्यति जगन्माता ऋषिता किल हेतिभिः तथा गुरु महाभागो यथा दुःखं न जायते प्रजामोदेवपादालन्तां स्तुत्वा तदनुज्ञया प्रह्लादोवाच स्तौमि देवीं महामायां सृष्टिस्थित्यन्तकारिणीं सर्वेषां जननीं शक्तिं भक्तानां भयङ्करीं व्यासोवाच इत्युक्त्वा विष्णुभक्तस्तु प्रह्लादः परमार्थवितो तुष्टावजगतां धातरीं कृताञ्जलिपुटस्तदा माला सर्पवदा भाति यस्यां सर्वं चराम्यं सर्वाधिष्ठानरूपाय तस्यै ह्रीं मूर्तये नमः त्वत्तस्सर्वमिदं विश्वं सापरञ्जङ्गमं तथा अन्ये निमित्तमात्रास्ते कर्तारस्तव निर्मिता नमो देवी महामाये सर्वेषां जननी स्मृता को भेदस्तव देवेषु दैत्येषु स्वकृतेषु मातुः पुत्रेषु को भेदोऽप्यशुभेषु शुभेषु च तथैव देवेष्वस्मासु न कर्तव्यस्त्वयादुना
यादृशास्तादृशा मातस्तुतास्ते दानवा किल युधस्त्वं विश्वजननी पुराणेषु प्रकीर्तिता ते विस्वार्थपरानो न यथैव वयमभ्युतो नान्तरन्दैत्यसुरयोर्भेदोऽयं मोहसम्भवः धनदारादिभोगेषु वयं सक्तादिवानिशम् तथैव देवादेवेशि को भेदो सुरदेवयोः तेऽपि कश्यपदा यादा वयत्तत्सम्भवाखिल कृतो विरोधसम्भूतिर्जाता मातस्तवाधुना न तथा विहितं मातस्त्वयि सर्वसमृद्धे साम्यतैव त्वया स्थाप्य देवेष्वस्मात् शुचैव हि गुणं व्यतिकरात् सर्वे समुत्पन्नाः सुरासुराः गुणान्विता भवेयुस्ते कथं देहभृतो मरा कामः क्रोधश्च लोभश्च सर्वदेहेषु संस्थिताः वर्तन्ते सर्वदा तस्मात् को विरोधी भवेज्जनः त्वयामितो विरोधोऽयं कल्पितः किल कौतुकादो मन्यामहे विभेदेन नूयं युद्धऋदृक्षया अन्यथा खलु भ्रातॄणां विरोधः कीदृशो नघे त्वञ्चेन्नेच्छसि चामुण्डे वीक्षितुं कलङ्क्रियो ज्ञानामि धर्मन्धर्मन्ये वेद्मिजाहं शतक्रतुं तथापि कलहोऽस्माकं भोगार्थं देवि सर्वदा एकः कोऽपि न शास्ति संसारे स्नान् ते एकः कोऽपि न शास्तास्ति संसारे त्वां विनाम्बिके तुर्हावतस्तु कः कर्तुं क्षमते वचनं बुधः देवासुरैरयं सिन्धुर्मथितः समये क्वचिदो विष्णुना वेदो वेदसुरारत्नचलेन वै त्वया सौ कल्पितः शौरेः पालकत्वे जगद्गुरुः तेन लक्ष्मीः स्वयं लोभात् गृहीतामरसुन्दरी ऐरावतसतेन्द्रेण पारिडादोदकामदुको उच्चैर्वासुरैः सर्वं गृहीतं वैष्णवैच्छया अनयं तादृशं कृत्वा जाता अन्ययायन सुरानूनं पश्यत्वं धर्मलक्षणं संस्थापिता सुरानूनं विष्णुना बहुमानिना नूनं दैत्या पराभूवन् पश्यन्त्वं धर्मलक्षणं क्व धर्मः कीदृशो धर्मः क्व कार्यं क्व च साधुदा कथयामि च कस्याग्रे सिद्धं मयमांसिकं मतं तारिका युक्तिवादज्ञा विधिज्ञा वेदवादकाः सकरदृक्मं विश्वं विवदन्ते जडात्मकाः कर्ता भवति ते तस्मिन् संसारे विदते किल विरोधः कीदृशस्तत्र चैककर्मणि वै मिथः वेदेनैकमतिः कस्माच्छास्त्रेष्वपि तथा पुनः नैकवाक्यं वचस्तेषामपि वेदविदां पुनः यतस्वार्थपरं सर्वं जगत्स्थावरजङ्गमम् निःस्पृहः कोऽपि संसारे न भवेन्न भविष्यति शशिनाथ गुरोर्भार्या हृता ज्ञात्वा बलादपि गौतमस्य रथेन्द्रेण जानता धर्मनिश्चयं गुरुणा न च भार्या च भोक्ता गर्भवती बला शप्तो गर्भगतो बालः कृतश्चान्दस्तथा पुनः विष्णुना च शिरश्चिन्नं राहोश्चक्रेण वै बलात् अपराधं विना कामं ददा सत्त्वपदाम्बिके पौत्रो धर्मपदां शूरः सत्यव्रतपरायणः यज्वा दानपतिः शान्तः सर्वज्ञः सर्वपूजकः कृत्वाथ वामनरूपं हरिणाच्छलवेदिना वञ्चितो सौबलिः सर्वं ऋतं राज्यं पुरा किल तथापि देवान् धर्मस्तान् प्रवदन्ति वनेषिणः वदन्ति चाटुवादांश धर्मवादाञ्जयङ्गताः एवं ज्ञात्वा जगन्मातर्यथेच्छसि तथा कुरु शरणादानवा सर्वे जहिवा रक्षवा पुनः श्रीदेव्युवाच सर्वे गच्छत पातालं तत्र वासं यथेप्सितं षष्ठोऽध्यायः वर्गः मन्त्रः अध्यायः कुरुद्दन्तानवा सर्वे निर्भया गतमन्यवः कालप्रतीक्षो युष्माभिः कारणस्य शुभे शुभे सुनिर्वेदपरायणां वै सुखं सर्वत्र सर्वदा त्रैलोक्यस्य च राज्येऽपि न सुखं लोभचेतसा कृतेऽपि न सुखं पूर्णं सस्पृहाणां फलैरपि तस्मात् त्यक्त्वा महिमेतां प्रयान्त्वद्य महीतलम् ममाज्ञां पुरतकृत्वा सर्वे विगतकल्मषाः व्यासुवाच तच्छ्रुत्वा वचनं देव्यासरे त्यक्त्वा रसातलां प्रणम्य सर्वे गताः शक्त्याभिरक्षिताः अन्तर्दधे ततो देवी देवास्वभुवनं गताः त्यक्त्वा वैरं ददा सर्वे ते तदा देवदानवाः एतदाख्यानमखिलं यशृणोति वदद्यतो सर्वदुःखविनिर्मुक्तः प्रयाति पदमुत्तमम् श्रीमद्देवी वामदेवापुराणे चतुर्थस्कन्धे पञ्चदशोऽध्यायः जगदम्बौदयो सुतम्बुजकैतरः ओम इदं विष्णुर्विजक्रमे त्रेधा निदधे पदं समूहवस्यपां सुरे जनमे जय उवाच भृगुशापान् मुनिजृष्ट हरेरद्भुतकर्मणः अवतारा कथञ्जाता कस्मिन् मनवन्तरे विभो विस्तराद्वदधर्मज्ञ अवतारकथां हरेः पापनाशकरीं ब्रह्मन् श्रुतां सर्वसुखावहां व्यास उवाच शृणुराजन् प्रवक्ष्यामि अवतारान् हरेर्यथा यस्मिन् मनवन्तरे जाता युगे यस्मिन् नराधिपो येन रूपेण यत्कार्यं कृतं नारायणेन वै तत्सर्वं निरुपवक्ष्यामि संक्षेपेण तवाधुना धर्मस्यैवावतारो भूच्चाक्षुषे मनसम्भवे नरनारायणौ धर्मपुतरौ ख्यातौ महीतले अथ
वैवस्वताख्येऽस्मिन् द्वितीये तु युगे पुनः दत्तात्रेयावतारोत्रेः पुत्रत्वमगमद्धरी ब्रह्मा विष्णु सदा रुद्रश्रयो मे देव सत्तमाः पुत्रस्त्वमगन्धेवा सतरासया तस्यात्रैर्भार्यया वृदा अनसूया त्रिपत्नी च सती नामुत्तमा सती या सम्प्रार्थिता देवा पुत्रत्वमगमं स्त्रयः ब्रह्मा भूत सोमरूपस्तु दत्तात्रेयो हरिस्वयं दुर्वासा रुद्ररूपो सो पुत्रत्वन्ते प्रपेदिरे नृसिंहस्यावतारस्तु देवकार्यार्थसिद्धे चतुर्थे तु युगे जातो द्विधारूपो मनोहरः हिरण्यकशिपो सम्यक् वदाय भगवान् हरिः चक्रे रूपं नारसिंहं देवानां विस्मयप्रदा बलेर्नियमनार्थाय श्रेष्ठे त्रेतायुगे तथा चकाररूपं भगवान् वामनं कश्यपान् मुनेः छलयित्वा मखे भूपं राज्यन्तस्य जगारः पाताले स्थापयामास बलिं वामनरूपधृको युगे चैकोनविंशेऽथ त्रेताख्ये भगवान् हरिः जमदग्निसुतो जातो रामो नाम महाबलः क्षत्रियान्तकर श्रीमान् सत्यवादी जितेन्द्रियः दत्तवान् मेदिनीं कृष्णां कश्यपाय महात्मने यो वै परशुरामाख्यो हरेरद्भुतकर्मणः अवतारस्तु राजेन्द्र कथितः पापनाशनः त्रेतायुगे रघुर्वंशे रामो दशरथात्मजः नरनारायणांशौ द्वौ जातौ भुवि महाबलौ अष्टाविंशे युगे शस्तौ द्वापरेऽर्जुनशौरिणौ धराभारावतारार्थं जातौ कृष्णार्जुनौ भुवि कृतवन्तौ महायुद्धं कुरुक्षेत्रे दारुणम् एवं युगे युगे राजन्नवतारा हरे खिलो भवन्ति बहवः कामं प्रकृतेरनुरूपतः प्रकृतेरखिलं सर्वं वशमेतज्जगत्त्रयम् यथेज्रतसैवेयं रामयत् निशं जगदो पुरुषस्य प्रियार्थं सारचयत्यखिलं जगदो सृष्ट्वा पुरा हि भगवान् जगदेतच्चराचरं सर्वादे सर्वगश्चासौ दुर्ज्ञेयः परमो व्ययः निरालम्बो निराकारो निःस्पृहश्च परात्परः उपदितस्त्रिता भाति यस्या सा प्रकृतिः परा उत्पत्तिकालयोगात् सा भिन्ना भाति शिवा तदा सा विश्वं कृते कामं सा पालयति कामदा कल्पान्ते संवरत्येव रुद्ररूपा विश्वमोहिनी तया युक्तो दृढब्रह्मा विष्णुपाद्यतयान्वितः रुद्रसंहरते कामं तया सम्मिलितः शिवः सा चैवोत्पाद्य काकुत्स्थं पुरा वै नृपसत्तमम् कुत्रचित् स्थापयामासो दानवानां जयाय च एवस्मिंश्च संसारे सुखदुःखान्विताः किलो भवन्ति प्राणिनः सर्वे विधितन्त्रनियन्त्रिताः श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रं संहितायां चतुर्दशस्कन्धे हरेर्नानावतारवर्णनं षोडशः जय जगदम्ब उदयोस्तु ॐ ऐं ह्रीं क्लीं चण्डायै विच्चे जनमे जयोवाच वाराङ्गना स्वयाख्याता नरनारायणाश्रमे एकन्नारायणं शान्तं कामयाना स्मरातुरा शप्तुकामस्तदा जातो मुनिर्नारायणश्चताः निवारितो नरेणाथ भ्रात्रा धर्मविदा नृपो किं कृतं मुनिनाथेन व्यसने समुपसरेताभिः सङ्कल्पितेनाथ कामार्थाभिर्वशं मुने शक्रेणोत्पादिताभिश्च बहुप्रार्थनया पुनः याचितेन विवाहार्थं किं कृतं तेन जिष्णुना इत्येतज्जिरोधुमिच्छामि जरिदन्तसमौषधं नारायणस्य मे ब्रूहि विस्तरेण पितामहो व्यासोवाच शृणुरादन् प्रवक्ष्यामि यथा तस्य महात्मनः धर्मपुत्रस्य धर्मन्य विस्तरेण वदामि ते क्षप्तुकामस्तु सन्दृष्टो नरेणाथ यदा हरिः वारितोऽसौ समाश्वास मुनिर्नारायणस्तदा शान्तकोपस्तदोवाच तास्तपस्वी महामुनिः स्मितपूर्वमिदं वाक्यं मधुरं धर्मनन्दनः अस्मिन् जन्मनिवार्वञ्जः कृतसङ्कल्पवाहनम् आवां भ्याञ्जनकर्तव्य सर्वदादारसङ्ग्रहः तस्मात् गच्छन्तु त्रिदिवं कृपां कृत्वा ममोपरि धर्मज्ञानप्रकुर्वन्ते व्रतभङ्गं परस्य वै शृङ्गारेऽस्मिन् रसे नूनं सायी भावो रतिस्मृतः कथं करोमि सम्बन्धन्तर्भावे सुलोचना कारणेन विना कार्यं न भवेदिति निश्चयः कविभिः कथितं शास्त्रे स्थायी भावो रसः किल धन्यस्सुचार सर्वाङ्गसभाग्यो हन्तरातले प्रीतिपादरं यतो जातो भवति नाम कृत्रिमा भवतीभिः कृपां कृत्वा रक्षणीयं व्रतं मम भविष्यामि महाभागा परिरप्यन्यजन्मनि अष्टाविंशे विशालाक्षो द्वापरेऽस्मिन् धरातले देवानाङ्कारसिद्धिर्तं प्रभविष्यामि सर्वथा तदा भवत्यो मद्दाराः प्राप्य जन्म पृथक् पृथक् भूपतीनां सुधा भूत्वा पत्नी भावं गमिष्यथो इत्याश्वास्य हरिस्तास्तु प्रतिश्रुत्य परिग्रहं व्यसर्जयत् स भगवान् जग्मुजश्च विगतज्वराः एवं विसर्जितास्तेन गताः स्वर्गं तदाङ्गनाः शक्राय कथयामासुः कारणं सकलं पुनः आश्रित्य मघवांसाभ्यो व्रतान्तस्य विस्तरात् दुष्टावतं महात्मानन्नारे दृष्ट्वा तथोर्वशीः इन्द्र उवाच अहो धैर्यं मुनेः कामं तथैव च तपोबलं येनोर्वश्यस्वतपसा तद्रुग्रूपाः प्रगर्विलाः इति स्तुत्वा प्रसन्नात्मा बभूव सुरराट्ततः नारायणोऽपि धर्मात्मा तपस्याभिरतो भवत् इत्येतत् सर्वमाख्यातं मुनेर्वृत्तान्तमद्भुतं नारायणस्य सकलं नरस्य च महामुनेः तौ हि कृष्णार्जुनौ वीरौ भूभारहरणाय च जातौ तौ भरतजरेडभृभोः शापवशादियो राजोवाच गृह्णावतारकृतं विस्तरेण वदस्व मे सन्देहो मम चित्तेऽस्ति तं निवारय मानदो ययो पुत्रात्ममापन्नौ हर्यनन्तौ महाबलौ
देवकी वसुदेवौ तौ दुःखभाजौ कथं मुने कंसेन निगडे बद्धौ पीडितौ बहुवत्सरान् ययोः पुत्रो हरिः साक्षात् तपसा तोषितो भवतो जातो सोमधुरायान्तु गोकुले सकतं गतः कौसम्मतवा द्वारवत्यान्निवासं कृतवान् गतम् पित्रादिसेवितं देशं समृद्धं पावनं किल त्यक्त्वा देशान्तरे नार्ये गतवान् स कथं वरि कुलञ्जद्विषशापेन कथमुत्सादितं हरेः भारावतारणं कृत्वा वासुदेवः सनातनः देहमोच तरथा जगाम च दिवं हरिः पापिष्ठानां च भारेण व्याकुलाभूच्च मेदिनी ये हता वासुदेवेन भारतेनामितकर्मणा लुण्ठितायैर्हरेः पत्न्यस्ते कदञ्जनिपातिताः भीष्मो द्रोणस्तथाकर्णौ बाल्लीकोऽप्यथ पार्थिवः वैराटोऽथ विकर्णश्च धृष्टद्युम्नश्च पार्थिवः सोमदत्तादयः सर्वे निहताः समरे नृपो तेषामुत्तारितो भारश्चौराणान्नरतः कथा कृष्णपत्न्यः कथं दुःखं प्राप्ताः प्रान्ते पतिव्रताः सन्देहोऽयं मुनिश्रेष्ठ चित्ते मे परिवर्तते वसुदेवस्तु धर्मात्मा पुत्रदुःखेन तापितः त्यक्तवान् स कथं प्राणान्नममृत्युञ्जगामः पाण्डवा धर्मसंयुक्ता कृष्णे च निरताः सदा ते कथं दुःखभोक्तारो यभवन्मुनिदत्तमो द्रौपदी च महाभागा कथं दुःखस्य वामिनी वेदी मध्या च सञ्जाता लक्ष्मणसम्भवा किल सभायां सा समानीता रजो दोषसमन्विता बाला दुःशासनेनाथ देशकेशग्रहणगर्हिता पीडिता सिन्धुराज्ञात वनमध्यगता सती तथैव किजकेनापि पीडिता रुदतीवृष पुत्राः पञ्चैव तस्यास्तु निहता द्रौणिना गृहे सुभद्रायाः सुतो युद्धे बाल एव निबादितः तथा च देवकी पुत्रा षट्कंसेन निषूदिताः समर्थेनापि हरिणा दैवन्न कृतमन्यथा यादवानां तथा शापः प्रभावसे निधनं पुनः कुलक्षयस्तथा तीव्रस्तत्पत्नीनाञ्च लुण्ठनम् विष्णुनाथेश्वरेणापि साक्षान्नारायणेन च उग्रसेनस्य देवा वै दासवत् सततं कृता सन्देहोऽयं महाभागो तत्र नारायणे मुनौ सर्वजन्तु समानत्वं व्यवहारे निरन्तरा हर्षशोकादयो भावाः सर्वेषां सदृशाः कथम् ईश्वरस्य हरेर्जाता कथमप्यन्यता गतिः तस्माद्विस्तरतो ब्रूहि कृष्णस्य चरितं महद अलौकिकेन हरिणा कृतं कर्म महीतले ता आयुः क्षये दैत्या क्लेशेन महता पुनः क्वैश्वर्यशक्तिः प्रथिता हरिणा मुनिसत्तम रुक्मिणी हरणे नूनं गृहीत्वाथ पलायनं कृतं विवासदेवेन चौरवच्चरितं तदा मथुरामण्डलं त्यक्त्वा समृद्धं कुलसम्मतं जरासन्धभयात्तेन द्वारकागमनं कृतं तदा केनापि न ज्ञातो भगवान् हरिरीश्वरः किञ्चित् प्रब्रूहि मे ब्रह्मन् कारणं व्रजगोपनम् एते चान्ये च बहवः सन्देहा वासवीसुतो नाशयाद्य महाभागो सर्वज्ञो सिद्विजोत्तमो गोप्यस्तथैकः सन्देहो हृदयान्न निवर्तते पाञ्चाल्या पञ्चभर्तृत्वं लोके किन्न जुगुप्सितम् सदाचारं प्रमाणं हि प्रवदन्ति मनीषिणः वशधर्मः कथं तैस्तु समर्थैरपि संश्रितः भीष्मेणाविकृतं किं वादो देवरूपेण भूतते गोलकोतौ समुत्पाद्य यत्तु वंशस्य रक्षणम् धर्मनिर्णयः कामं मुनिभिः परिदर्शितः येन केनाप्यवायेन पुत्रोत्पादनलक्षणः श्रीमद्देवी भागवते महापुराणे अष्टादशसादरां संहितायां चतुर्थसन्धे सुराङ्गानां प्रति नारायणवरप्रदानं सप्तदशः जै जगदम्ब उदयोस्तु वै ह्रीं क्लीं चण्डायै विच्चे उवाच शृणुराजन् प्रवक्ष्यामि कृष्णसचरितं महोदवतारकारणं चैव देव्या चरितमद्भुतम् हरैकदा पराक्रान्ता रुदती चातिकर्षिता गोरूपधारिणी दीना भीता गच्छत्स्त्रिविष्टवम् पृष्ठाशकरेण किन्तेद्य भरतरे भयमिद्यत केन वै पीडितासिद्वं किन्ते दुःखं वसुन्धरे तच्छ्रुत्वेला तदोवाच शृणु देवेश मैखिलं दुःखं पृष्ठसि यत्त्वं मे भाराक्रान्तोऽस्मि मानदो जरासन्धो महापापी मागधेषु पतिर्मम शिशुपालस्तथा चैद्य काशिराजः प्रतापवान् रुक्मी च बलवान् कंसो नरकश्च महाबलः शाल्वसौवदेः क्रूरः केशीधेनुकवत्सकौ सर्वे धर्मविहीनाश्च परस्परविरोधिनः पापाचारा मदोन्मत्ता कालरूपाश्च वार्धिवा तैरहं पीडिता शक्रभाराक्रान्ता क्षमा विभो किं करोमि क्व गच्छामि चिन्ता मे महती स्थिता पीडिताहं वराहेण विष्णुना प्रभविष्णुना चक्रजानीहि हरिणा दुःखतरङ्गता यतोऽहं दुष्टदैत्येन कश्यपस्यात्मजेन वै हृताहं हिरण्याक्षेण मग्नास्तस्मिन् महार्णवे तथा अशोकरूपेण विष्णुना निहतोऽप्यसौ दुरदाहं वराहेण स्थापिता हि चिराकृता नो चेद्रसातले स्वस्था स्थिता स्यां सुखशायनेन शक्तास्म्यद्देवेश भारं वोढुं दुरात्मनः अग्रे दुष्टसमायाति षष्टाविंशस्तथा कलिः तदाहं पीडिता चक्रगन्धस्म्या गन्तास्म्याशुरसातनं तस्मात् तं देवदेवेश दुःखरूपार्णवस्य च
पारदो भवभारं मे हरपादौ नमामि ते इन्द्र उवाच इले किन्ते करोम्यद्य ब्रह्माणं शरणं व्रज अहं तत्रागमिष्यामि तते दुःखं मरिष्यति तच्छ्रुत्वा दुरिता पृथ्वी ब्रह्मलोकं गता तदा शक्रोऽपि पृषदः प्राप्तः सर्वदेव पुरस्सरः सुरभीमागतान् तत्र दृष्ट्वा उवाच प्रजापते महीन्याद्वा महाराजो ध्यानेन समुपस्थिता तस्मात् द्रुतसि कल्याणे किन्ते दुःखं वदाधुना पीडितासि च केन त्वं पापाचारेण भूर्वदो उवाच कालिराजाति दृष्टोऽयं बिभेमि तद्भजातम् पापाचारा प्रजा तत्र भविष्यन्ति जगत्पते राजानश्च दुराचाराः परस्परविरोधिनः चौरकर्मरताः सर्वे राक्षसाः पूर्णवैरिणः तान् हत्वा बृहस्पतीन् भारं हरमेद्यपितामह पीडितास्मि महाराज सैन्यभारेण भूभृता ब्रह्मोवाचो नाहं शक्तस्तथा देवी भारावतरणे तव गच्छावस्सदनं विष्णोर्देवदेवस्य चक्रिणः सते भारापनोदं वै करिष्यन्ति जनार्दना पूर्वं मयापि ते कार्यं चिन्तितं सुविचार्य च तत्र गच्छ सुरश्रेष्ठ यत्र देवो जनार्दना व्यासवाच इत्युक्त्वा विदकर्तासौ पुरस्कृत्य सुरांश्च राम विष्णुसदनं मंसारूढ चतुर्मुखा दुर्डापवेदवाक्ये च भक्तिप्रवणमानसः मानुषः ब्रह्मोवाच मानसः ब्रह्मवाच सहस्रशीर्षास्तमसे सहस्राक्षः सहस्रपाद त्वं वेद पुरुषः पूर्वं देवदेवः सनातनः भूतपूर्वं भविष्यच्च व्रतवानं च यद्विभो अमरत्वं त्वया दत्तमस्माकं च रमापते एतावान् महिमा तेऽस्ति को न वेत्ति जगत्त्रये त्वं कर्ताप्यपिता हन्ता त्वं सर्वगतिरीश्वरः व्यास उवाच ईतिडतः प्रभुर्विष्णु प्रसन्नो वर्णध्वजः दर्शनं च ततो देभ्यो ब्रह्मादिभ्यो मलाशयः पप्रच्छ स्वागतं देवान् प्रसन्नवदनो हरिः ततः स्वागमने तेषां कारणं च सविस्तरः तमुवाचाब्जोदन्त्वा धरा दुःखं च संस्मरन् भारावतरणं विष्णो कर्तव्यं ते जनार्दन भुवि धृत्वावतारं त्वं द्वापरान्ते समागते हत्वा दृष्टान् नृपानुर्व्याहर भारन्दयानिधे विष्णुरुवाच नाहं स्वतन्त्रैवात्र न ब्रह्मा न शिवस्तथा नेन्द्रोऽग्निर्नयमस्त्वष्टा न सूर्यो वरुणस्तथा यो योगमायावशे सर्वमिदं स्थावरजङ्गमं ब्रह्मादिस्तम्भपर्यन्तं ग्रथितं गुणसूत्रतः यथा सा स्वेच्छया पूर्वं कर्तुमिच्छति सुव्रतो तथा करोतु द्वैता वयं सर्वेऽपि तदवशः यद्यां स्यां स्वतन्त्रो वै चिन्तयन्तु धिया किल कुतो भवं मत्स्य वपुः कच्छपो वा महार्णवे तिर्यज्ञो न जको भोगः काकेर्ति किं सुखं पुनः किं पुण्यं किं बलं तत्र क्षुद्रयो निगतस्य मे कोलो वाथ नृसिंहो वा वामनो वा भवं कुतः जमदग्निसुतः कस्मात् सम्भवेयं पितामहो नृशंसं वा कथं कर्म कृतवानस्मि भूतले क्षतजयसुहृदान् सर्वान् पूरजेयं कथं पुनः तद्गतं जमदग्नेश्च पुत्रो भूत्वा द्विजोत्तमः क्षत्रियान्न तवानाजौ निर्दयौ गर्भगानति रामो भूत्वा तदेवेन्द्रो प्राविशद्दण्डकं वनं पदातिश्चिरवासाश्च जटावल्कलवान् पुनः असहायो ह्यपाथेयो भीषणे निर्जने वने कुर्वन्नाखेटकं तत्र व्यचरं विगतत्रपः न ज्ञातवान् मृगं हेमं मायया विहितस्तथा उट्टजे जानकीं त्यक्त्वा निर्गतस्तत्पदानुगः लक्ष्मणोऽपि च तान् त्यक्त्वा निर्गतो मत्पदानुगः वारितोऽपि मयात्यर्थं मोहितः प्राकृतैर्गुणैः भिक्षुरूपं तथा कृत्वा रावणः कपटाकृतिः जहारतरसा रक्षो जानकीं शोककर्षिता दुःखार्तेन मया तत्र रुदितं च वने वने सुग्रीवेण च मित्रत्वं कृतं कार्यवशान्मया अन्यायेन हतो वादे शापाच्चैव निवारितः सहायान् वानरान् कृत्वा लङ्कायान् जलितः पुनः बद्धोऽहं नागभाषैष लक्ष्मणश्च ममानुजः विसञ्ज्ञौ पतितौ दृष्ट्वा वानरा विस्मयङ्गताः गरुडेन गता तथा गद्यो मोषितो भ्रातरौ किलो चिन्ता मे महती जाता दैवं किं वा करिष्यति हृतं राज्यं वने वासोऽमृतस्तातः प्रिया हृता युद्धं कष्टं ददात्येवमग्रे किं वा करिष्यति प्रथमं तु महद्दुःखं राज्यस्य वनाश्रयं राज्यपुत्रान्वितस्यैव धनहीनस्य मे सुरा वराटिकापि पित्रा मे न दत्तावन निर्गमे पदातिरसहायोऽयं धनहीनश्च निर्गतः चतुर्दशैव वर्षाणि नीतानि ददा मया क्षातरं धर्मपरित्यज्य व्याधवृद्ध्या महावने दैवाद्युद्धे जयः प्राप्तो निहतोऽसौ महासुरः आनीता च पुनः सीता प्राप्तायोध्या मया तथा वर्षाणि कतिचित् तत्र सुखं संसारसम्भवं प्राप्तं राज्यं च सम्पूर्णं कोसलानधिष्ठता पुरैवं वर्तमानेन प्राप्तराज्येन वै तदा लोकापवादभीतेन त्यक्ता सीतेव नेमया कान्ताविरहं दुःखं पुनः प्राप्तं दुरासतं पातालं सा गता पश्चात् धरां भीत्वा धरात्मजा एवं रामावतारेऽपि दुःखं प्राप्तं निरन्तरं परतन्त्रेण मे नूनं स्वतन्त्रः को भवेत् तदा
पश्चात् कालवशात् प्राप्त सर्गो मे भ्रातृभिः सह परतन्त्रसखा वार्ता वक्तव्या विबुधेन वै परतन्त्रोऽस्म्यां नूनं पद्मयोनि निशामय तथा त्वमपि रुद्रश्च सर्वे चान्येतरोत्तमाः देवी भागवते महापुराणे अष्टादशसाध्यान्ते ब्रह्माण्डं प्रति विष्णुवाक्यन्नामाष्टादशोऽध्याया जय जगदम्ब उदयोस्तु ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे उवाच इत्युक्त्वा भगवान् विष्णु पुनराह प्रजापतिं यन्माया मोहितः सर्वो तत्त्वं जानाति नो जनाः वयं मायावृता कामं न स्मरामो जगद्गुरुं परमं पुरुषं शान्तं सच्चिदानन्दमं व्ययम् अहं विष्णुरहं ब्रह्मा शिवोऽहमिति मोहिताः न जानीमो वयं धातः परं वस्तु सनातनं यन्मायामोहितश्चाहं सदा वर्ते परात्मनः परवान् दारुपाञ्चाली मायिकस्य थावशे भवता विदता दृष्ट्वा विभूतिस्तस्य जातपदा कल्पादौ भवयुक्तेन मयापि च सुधार्णवे मणिद्वीपे मन्दारविटपे रासमण्डले समाजे तत्र सा दृष्टा श्रुता न वचसापि च तस्मात् तां परमां शक्तिं स्मरन् वद्यसुराः शिवां सर्वकामप्रदां मायामाद्यां शक्तिं व्यास उवाच इत्युक्त्वा हरिणा देवा ब्रह्माद्या भुवनेश्वरीं सस्मरुर्मनसा देवीं योगमायां सनातनीम् मात्रा तदा देवी प्रत्यक्षं दर्शनं तदौ भाषाङ्कुशपरा भीतिधरा देवी च पारुणा दृष्ट्वा देवां सुदर्शना देवाऊचुः ऊर्णनाभाद्यथा तन्तुर्विस्फुलिङ्गा विभावसोः तथा जगद्यदे तस्या निर्गतं तान्नता वयम् यन्मायाशक्तिसंक्लुब्धं जगत्सर्वं चराचरं ताञ्चिद्धं भवनाधीशाङ्गस्मरामः करुणार्णवः यदज्ञानाद्भवोत्पत्तिर्यज्ञानाद्भवनाशनं संविद्रूपाञ्च तां देवीं स्मरामः सा प्रचोदयात् महालक्ष्मी च विद्महे सर्वशक्ते च धीमहि तन्नो देवी प्रचोदयात् मातर्नता स्म भवनार्ति हरे प्रसीद शन्नो विदेहि कुरु कार्यमिदं दयार्द्रे भारं हरस्व विनिहत्य सुरारिवर्गं मय्या महेश्वरिदां कुरुषं भवानी यज्ञं भुजाक्षिदेशेन सुरान् कदाचित् किन्ते क्षमारणमुखे शिशरैः प्रहर्तुम् एतत्त्वयैव कथितन्ननु यक्षरूपं धृत्वा तृणन्तहौता शपदाभिलाषैः कुजोऽथ यवनेन्द्रसुतश्च केशी बार्हद्रथो बकबकी खरशाल्वमुख्याः येन्ये तथा नृपतयो भुवि सन्ति वा तांस्त्वं हत्वा हरस्व जगतो भरमाशु मातः ये विष्णुना निहता किल शङ्करेण ये वा विगृह्य जलजाक्षपुरन्दरेण ते सुखं सुखकरं सुसमीक्षमाणाः सङ्खेश्वरैर्विनिहता निजलीलया ते शक्तिं विना हरिहरप्रमुखासुराश्च नैवेश्वरा विचलितुं तव देवदेवी किन्धारणा विरहतः प्रभुरप्यनन्दो धर्तुं धराञ्चरदनी शकलावतंसे इन्द्र उवाच वाचा विना विधिरलं भवति अविजवं कर्तुं हरिक्यमुरराम रमारहितोदपातुं संहर्तुमीश उमयोजित ईश्वर किं देताभिरेव सहिता प्रभवः प्रजेशा विष्णुरुवाच कर्तुं प्रभुर्न द्रुहिणो न कदाचनाहं नापेश्वरस्तव कलारहितस्त्रिलोक्याः कर्तुं प्रभुत्वमनघेत्र तथा विहर्तुं त्वं वै समस्तविभवेश्वरि भासि नूनम् व्यास उवाच एवं सुधा तदा देवी तानाह विभुदेश्वरा न किं तत्कार्यं वदन्त्वद्य करोमि विगतज्वरा असाध्यमपि लोकेऽस्मिंस्तत्करोमि सुरेप्सितं शंसन्तु भवतां दुःखं धरायाश्च सुरोत्तमाः देवाऊचुः वसुदेयं पराक्रान्ता सम्प्राप्ता विपदान् प्रति रुदति वेपमाना च पीडिता दुष्टभूभुजैः भारापहरणं जास्याः कर्तव्यं भुवनेश्वरी देवानामीप्सितं कार्यमेतदेवाधुना शिवे आदितस्तु पुरा मातध्वजा महिषरूपवृतो दानवोतिबलाक्रान्तस्तस्याश्च कोटिजः तथा शुम्भो निशुम्भश्च रक्तबीजस्तथा परः चण्डमुण्डौ महावीर्यौ तथैव धूम्रलोचनः दुर्मुखो दुस्सह चैव करालश्चादिवीर्यवान् अन्ये च भवक्रूरा स्वयेव च निपातिताः तथैव च सुरारींश्च जहि सर्वान् महेश्वरान् भारं हरधरायाश्च दुर्धरं दुष्टभूभुजां व्यास उवाच इत्युक्त्वा सा तदा देवी देवानाहम्बिका जिवासं रहसि यासितापाङ्गी मेघगम्भीरया गिरा श्रीदेव्या च मयेदं चिन्तितं पूर्वमंशावतरणं सुराः भारावतरणं चैव यथा स्याद्दुष्टभूभुजाम् मया सर्वे निहन्तव्या दैत्येशे ये महीभुजः मागध्याद्या महाभागा स्वशक्त्या मन्दतेजसा भवद्भिरंशैरवतीरन्तरातले मच्छक्तियुक्तैः कर्तव्यं भारावतरणं सुराः कश्यपो भार्या सार्धं दिविजानां प्रजापतिः यादवानां कुले पूर्वं भविता न गतन्तुभिः तथैव पुरुषापाद वै भगवान् विष्णुरव्ययः अंशेन भविता तत्र वसुदेवसुतो हरिः तदाहं प्रभविष्यामि यशोदायां च गोकुले कार्यं
सर्वं करिष्यामि सुराणां सुरसत्तमाः कारागारे गतं विष्णुं प्रापयिष्यामि गोकुले शेषं च देवकी गर्भात् प्रापयिष्यामि रोहिणीं मच्छक्त्योपचितौ तौ च कर्तारौ दुष्टसंशयम् दुष्टानां भूभुजां कामं द्वापरान्ते सुनिश्चितं मिन्द्रांशोऽभ्यर्डनः साक्षात् करिष्यति बलक्षयम् धर्मांशोऽपि महाराजो भविष्यति युधिष्ठिरः वायव्यंशो भीमसेनाश्च अश्विन्यंशं च यमावपि वसोरंशोदकाङ्गेय करिष्यति बलक्षयं रजन्तु च भवेद्योद्यो भवन्तोद्योधरा भवतु दुस्थिरा भारावतरणं नूनं करिष्यामि सुरोत्तमाः कृत्वा निमित्तमात्रांस्तान् सशक्त्याहन्न संशयः कुरुक्षेत्रे करिष्यामि क्षत्रियाणां च संक्षयम् असूयेर्ष्यामति तृष्णा ममताभिमता स्पृहा जिगीषामदनो मोहो दोषैर्नक्षन्ति यादवाः ब्राह्मणस्य च शापेन वंशनाशो भविष्यति भगवानपि शापेन त्यक्षत्येतत्कलेवरं भवन्तो विनिजाङ्गैश्च घाया शार्ङ्गधन्वनः प्रभवन्तु स नारीका मथुरायाञ्च गोकुले व्यासोवाच इत्युक्त्वान्तर्दधे देवी योगमायापराधना सदरा वै सदा सर्वे जग्मस्वान्यालयानि च तथापि सुराजात तस्या वाक्येन दोषिता ओषधिविरुधोपेता बभूव जनमेजय प्रजाश्च सुखिनो जाता द्विजाश्चापुरमहोदयम् सन्तुष्टा मुनयः सर्वे बभूवुर्धर्मतत्पराः श्रीमद्देवी भागवते महापुराणाष्टादशसन्धे दैवान् प्रति देवी वाक्यवर्णनम् एकोनविंशोऽध्यायः जय जगदम्ब उदयो ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सौवाच ऋणुभारतभक्षामि भारावतरणं तथा कुरुक्षेत्रे प्रभाते च क्षपितं यदुवंशे समुत्तरविष्णोरमिततेढा भुगुशापप्रतापेन महामायाबलेन च क्षितिभारसमुद्धारनिमित्तमिति मे मतिः मायया वेदो योगो विष्णोर्जन्मधरातले किञ्चित्रं नृपदेवी सा ब्रह्मविष्णुसुरानपे नर्तयत्यनिशं माया त्रिगुणानपरान् किमो गर्भवासोद्भवं दुःखं विण्मुतरस्नायुसंयुतं विष्णोरापादितं सम्यगमिका विगतलीलया पुरा रामावतारोपे निर्जरा वानराः कृताः विदितन्ते यदा विष्णोर्दुःखशापेन मोहितः ममेति पाशेन सुदृढेन नरादिभो योगिनो मुक्तसङ्गाश्च भुक्तिकामा मुमुक्षवः तामेव समुपासन्ते देवीं विश्वेश्वरीं शिवां यद्भक्तिलेशलेशांशलेशलेशलवांशकम् लब्ध्वा मुक्तो भवेज्जन्तुस्तान्न सेवेत को जनः भुवने शीतेवग्रेव ददाति भुवनत्रयम् मां बाहेत्यस्य वचसो देया भावा दृढान्विता विद्या विद्येति तस्याद्वे रूपे जानीहि पार्थिवो विद्ययामुच्यते चन्दुरबद्धरे विद्यया पुनः ब्रह्मा विष्णुशरुद्रश्च सर्वे तस्यापशानुगाः अवताराः सर्वैव यन्त्रिता इव दामभिः कदाचिच्च सुखं भुङ्क्ते वैकुण्ठे क्षीरसागरे कदाचित् कुरुते युद्धं दानवैर्बलवत्तरैः हरिः कदाचिद्यज्ञानवैविततान् प्रकरोति च कदाचिच्च तपस्तीव्रं तीर्थे चरति सुव्रतः कदाचिच्छयनेशेते योगनिद्रामुपाश्रितः न स्वातन्त्र्य कदाचिच्च भगवान् मधुसूदनः तथा ब्रह्मा तथा रुद्रस्ततेन्द्रो वरुणो यमः कुबेरोऽग्निरवीन्दू च तथान्ये सुरसत्तमाः मुनेः सनकाद्याश्च वसिष्ठाद्यास्तथा परे सर्वेऽम्बावशका नित्यं पञ्चालीवनरस्य च पाञ्चालीवनरस्य च नसी प्रोता यथा गावो विचरन्ति वशानुगा तथैव प्रोता तथैव देवताः सर्वाः कालपाशनियन्त्रिताः हर्षशोकादयो भावा निद्रातन्द्रालसादयः सर्वेषां सर्वदा देहिनां देहसंश्रिताः अमरा निर्डरा प्रोक्ता देवाश ग्रन्थकारकैः अभिधानतश्चार्थतो न ते नूनं तादृशा क्वचिद उत्पत्तिस्थितिनाशाख्या भावा येषां निरन्तरम् अमरास्ते कथं वाचा निर्जराश कथं पुनः कथं दुःखा विभूता वाचायन्ते विबुधोत्तमाः कथं देवाश वक्तव्या व्यसने क्रीडतं कथं क्षणादुत्पत्तिनाशश्च दृश्यन्तेऽस्मिन्न संशयः जलजानां च कीटानां मशकानां तथा पुनः भवानकथं जयजामायुषोऽन्ते मरा स्मृता ततो वर्षायुषश्चापि शतवर्षायुषस्तथा मनुष्या ह्यमरा देवास्तस्माद् ब्रह्मा परस्मृतः रुद्रस्तथा तथा विष्णु क्रमशश्च भवन्ति हि नश्यन्ति क्रमशश्च वर्धन्ति चोत्तरो नूनं देव देहवतो नाशो मृत्यस्योत्पत्तिरेव च चक्रवद्भ्रमणं राजं सर्वेषां नात्र संशयः मोहजालावृतो चन्दुरमक्षते न कदाचनो माययां विद्यमानायां मोहजालं न नश्यति उत्पित्सुकाल उत्पत्तिः सर्वेषां नृपजायते तथैव नाशः कल्पान्ते ब्रह्मादीनां यथा क्रमम् निमित्तं यस्य यन्नाशे स घातयति तन्नृपो नान्यथा तद्भवेत् नूनं विधिना निर्मितं तु जन्म मृत्युजरा व्याधि दुःखं वा सुखमेव वा
तत्तथैव भवेत् कामं नान्यथेह विनिर्णयः सर्वेषां सुखदो देवो प्रत्यक्षो श्रीभास्करो न नश्यति तयो पीडा क्वचित् तद्वैति सम्भवः भास्करस्य सुतो मन्दः क्षयी चन्द्रः कलङ्कवान् पश्य राजन् विधे सूत्रं दुर्वारं महतामपि वेदकर्ता जगद्रड्डा बुद्धिदस्तुर्मुखः सोऽपि विक्लवतां प्राप्तो दृष्ट्वा पुत्रीं सरस्वती शिवस्यापि मृता भार्या सती दग्ध्वा कलेवरं सोऽभवद्दुःखसन्तप्तः कामार्तश्च जनार्तिः कामाग्निदग्धदेहस्तु कालिन्द्यां पतितः शिवः सा वृषामलजा जाता तन्निदाघवशानुरूपो कामार्तोर्माणसो नग्नसोऽपि भृगोर्वनाम गतः प्राप्तोत भृगुणा शप्तः कामातुरो भृशम् पतत्वद्यैव देलिङ्गं निर्लज्जेति वृषङ्गिलोपभोचामृतवापीञ्च दानवैर्निर्मितां मुदे इन्द्रोऽपि च वृरो भूत्वा वाहनत्वं गतः क्षितौ आद्यस्य सर्वलोकस्य विष्णोरेव वेकिनः सर्वज्ञत्वं कुत्र प्रभुशक्ति कुतो गता यद्धेम मृगविज्ञानं न ज्ञातं हरिणा किल राजन्मायाबलं पश्य रामो हि काममोहितः रामो विरसन्दप्तो रोदभृशमातुरः यो पृच्छत्यपादमान्मूढः क्व गता जनकात्मजा भक्षिता भारता केन रुदन्नुच्चरतं ददः लक्ष्मणाहं मरिष्यामि द्वाचत्वारिंशतो लक्ष्मणाहं मरिष्यामि कान्ताविरदुःखिता त्वञ्चापि मम दुःखेन मरिष्यसि वनेनुजो आवयोर्मरणं ज्ञात्वा माता मम मरिष्यति शत्रुघ्नोऽप्यति दुःखार्थः कथं जीवितुमर्हति सुमित्रा जीवितं जह्यात् पुत्रव्यसनकर्षदा पूर्णकामाथ कैकेयी भवेत् पुत्रसमन्विता आसीते क्वगतासि त्वं मां विहाय स्मरातुरा हे मृगशावाक्षी मां जीवय कृशोदरी किं करोमि क्व गच्छामि त्वदधीनं च जीवितं समाश्वासे दीनं मां प्रियं जनकनन्दिनी एवं विलपता तेन रामेणामिततेजसा वने वने च भ्रमता नेक्षिता जनकात्मजा शरण्यः सर्वलोकानां रामः कमललोचना शरणं वानराणां स गतो माया विमोहितः सहायान् वानरान् कृत्वा भवन्दवर्णालयं जघान रावणं वीरं कुम्भकर्णं सहोदरम् आनीय च ततः सीतां रामो दिव्यमकारेत सर्वज्ञोऽपि हृतां मत्वा रावणेन दुरात्मना किं ब्रवीमि महाराज योगमायावलं महत यया विश्वमिदं सर्वं भ्रामितं भ्रमते किल एवं नानावतारेऽत्र विष्णुः शापवशङ्गतः करोति विविधाश्चेष्टा दैवाधीनः सदैव हि तथा तवाहं कथयिष्यामि कृष्णस्यापि विचेष्टितं प्रभवं मानुषे लोके देवकार्यार्थसिद्धये कालिन्दी पुलिने रम्ये यासीन् मधुवनं पुरा लवणे मधुपुत्रस्तु तत्रासीत् दानवो बली द्विजानां दुःखदपापो वरदानेन गर्विदाने दोषो महाभावः शत्रुघ्नेनाथसङ्ग्रामे तन्निहत्य मदोत्कटं वासिता मधुरा नाम पुरी परमशोभना स तत्र पुष्कराक्षो पुत्रो शत्रुनिषूदनहान्वेषराजे सूर्यवंशक्षेतान् तु यादवा प्रतिवेदिरे मथुरामुक्तिदां राजन् ययाति तनयः पुरा तत्रोत्पन्नः कश्यपामुष्य शापाश्च वरुणस्य वै वसुदेवोऽति विख्यातः शूरसेनस्तु तस्तदा अदितिर्देवकी जाता देवकस्य सुता तदा शापाद्वै वरुणस्याथ कश्यपानुकृता किलो कंस महाभाग देवकी गर्भसम्भवः अष्टमस्तु सुतः श्रीमांस्तव भक्ता भविष्यति किं करोमि कञ्चिद्य विमर्शमकरोत्तदा यन्नेनान्नमे मृत्युर्भवेदत्येव सत्वरम् पुनर्विचारयामास मनमे यहोस्तदा आपैनापि प्रकटता देहरक्षारुपस्थिताय विचिन्यप्रतापौ सप्तमाय पुत्रः जग्राहरामदारोहं देशेष्वागततापतो हाहाकारो महानभूतवसुदेवागामीनाद्या युद्धायोद्यतकर्मकाः मुञ्चेति पुरुषस्तन्ते तदाद्भुतसाहसाः कृपया मोचयामासुरदेवकीं देवमातरम् तद्युद्धमभवद्घोरं वीराणां च परसरं वसुदेवसहायानां कंसेन च महात्मनः वर्तमाने तथा युद्धे दारुणे लोमहर्षणे कंसं निवारयामासर्वद्धाये यदुसप्तमः पितृपदयं ते वीरपूजनीया च बादिशा न हन्तव्या तया वीरविवाहोत्सवसंगमे
स्त्री हत्या दुस्सा वीर कीर्तिग्नि पापकृत्तमा भूतमा विदमात्रेण न कर्तव्या विजानता अन्तरितेन केनापि शत्रुणा तव चास्य वा अधीते उदीरिते कृतो कुतो न स्यात् भागनर्थपरि प्रभो यशस्ते उदितेति कृतो न स्यात् भागनर्थपरि विभो यशस्ते विघाताय वसुदेव गृहध्वज हरिणा रचितावाणे गुणमाया विधानरूपो विवेशि वीरस्त्वं भूत्वा भूतभाषितभाषया यशो मूलविधा विघातार्थम् उपायस्तरिणा कृतः कृष्णसान हन्तव्या विवाह समये पुनः भवितव्यं महाराज भवेच्च कथमन्यथा एवं तैर्बोध्यमानोऽसौ निवृत्तो न भवत्यतः तदा वसुदेवोऽपि निधिज्ञः प्रतिवाक्तो गौरदत्यं रविमित्य दध्यरास्यामि देवनीपुरा नत्पन्ना तवतरभुजः जातं सुतं तुभ्यं न दास्यामि यदि प्रभो कुम्भीपाके प्रागोहे पतन्तु मम पूर्वजाः श्रुतवादवचनं सत्यं पौरवाये पुरस्थिताः ऊजुते दुरिता कंसं साधु साधु पुनः पुनः न विद्यमाने क्वापि वसुदेव महामनाः केशं मुञ्च महाभागो स्त्रीहत्यापातकं ददा यद्वृद्धैर्महात्मभिः क्रोधन्त्यं सत्यवाक्यान्मोदिताः ततो दन्दुवयो निर्वादित्राणि च तस्मनो जय शब्दप्रवेशान्मन्नस्तत्समुदिति तथाजगतं प्रतिमोच्चदेवकीमायशूरसुतस्दानीं जगामगेहं स्वजनानुवृत्तो नवोदयामि तमयस्तरस्वी श्रीमद्भागवते महापुराणे संहितायां चतुर्थस्कन्धे कृष्णावतार